आत्मचिद्व्यक्तिकारणेभ्यो नमो नमः। श्रीगुरुभ्यो नमः। अस्मिन् विश्वप्रसिद्धे श्री चंद्रशेखरेन्द्र सरस्वती विश्वमहाविद्यालये अस्मिन् सन्दर्भे शोभने भाषणं कर्तुं कश्चन अवकाशः लब्धः इति कृत्वा आत्मानं धन्यं मन्ये। तदर्थम् अवकाशं दत्तवद्भ्यः अधिकारिभ्यः विशिष्य मम अत्यन्तं परिचितेभ्यः सुहृत्कल्पेभ्यः नवीनमहोदयेभ्यः अन्येभ्यः संस्कृतविभाग अध्यापकेभ्यश्च धन्यवादान् निवेदयामि। विदुषः नत्वा प्रस्तुतविषये यथामति यथाकालं यथाशक्ति प्रस्तोतुम् उत्साहे। प्रथमं सर्वे सरलया संस्कृतभाषां श्रोतुम् अवगन्तुं शक्नुवन्ति वा इति मम प्रश्नः। संस्कृतेन मम भाषणम् अस्तु अथवा द्रविडभाषया अस्तु, वदन्तु भवन्तः। यतः संस्कृतेन एव अस्तु वा, सर्वे संस्कृतं सम्यक् जानन्ति वा? एवञ्च ग्रहणसामर्थ्यं विद्यते। यतः प्रस्तुतः विषयः अतीव स्वारस्यपूर्णः न भवति। तत्र अस्माकम् एतादृश उपन्यासश्रवणवेलायां केचन विषयाः श्रवणात् पूर्वमेव उत्साहदायकाः भवेयुः। केचन विषयाः अतीव कष्टेन उत्थाप्याकाङ्क्षा इति यथा वा वयं वदामः, तद्वत् आकाङ्क्षा उत्थापनीया। तादृशविषयः एव प्रायः मम दत्तः अयं विषयः अस्ति, भवन्तः जानन्ति इति चिन्तये। टेम्पल् आर्किटेक्चर् इति मम दत्तः विषयः, अथवा टेम्पल् मैनेज्मेंट इति दत्तः विषयः। एवञ्च मम भाषणवस्तु एतद् भवेत्। इदानीं विशिष्य द्रविडदेशे, तमिळ्नाडुप्रदेशे वा भवतु, समीपे आन्ध्रप्रदेशे वा भवतु, तदनन्तरं स्वल्प रीत्या कर्णाटकप्रदेशे, किञ्चित् भिन्नशैल्या केरलप्रदेशे, अत्यन्तं भिन्नशैल्या उत्तरप्रदेशे यानि मन्दिराणि सन्ति, आलयः इति वयं वदामः, तेषां विषये किञ्चित् इव प्रस्तोतव्यम् इति नवीनमहोदयेन अहम् आदिष्टः। अतः वस्तुतः तदर्थं विशिष्य सज्जीकरणं मया न कृतं। पूर्वं बहोः कालात् प्राक् यद्यत् पुस्तकादिषु मया दृष्टं विद्यते तदारभ्य तदवलम्ब्य एव अहं वक्तुम् इदानीं सन्नद्धोऽस्मि। अतः यद्यपि उत्साहः आरम्भे न भवेत्, किञ्चिदिव श्रमेण उत्साहं प्राप्य भवन्तः शृण्वन्तु इति अहं प्रार्थये। इदानीं वयं जानीमः, अस्माकं परम्परा, इदानीम् अयं विभागः अस्ति संस्कृत भारतीयसंस्कृतिः इति विभागस्य नाम विद्यते। भारतीया संस्कृतिः इत्युक्ते तत्र वेदस्य मुख्यं स्थानं विद्यते इति वयं जानीमः। वेदः एव प्रमुखः। भारतीयसंस्कृतिः कथं विद्यते इति यदि चिन्तयामः, वेदं प्रधानतया अवलम्ब्य वेदस्य अनुयायिनी परम्परा, वेदविरुद्धपरम्परा, एवञ्च वेदः एव मध्ये विद्यते। वेदं प्रधानीकृत्य तदवलम्बिनः तद्विरोधिनः इत्येवमेव पक्षद्वयमेव भारतीयसंस्कृतिः। यतः नास्तिकदर्शनमपि अस्माकं भारतीय आसीत् किल। एवञ्च तत्र वेदः विद्यते। अनुस्यूततया यदि पश्यामः, अन्या अपि काचन परम्परा, सा परम्परा तन्त्रपरम्परा इति वक्तव्या। वेदपरम्परा इत्युक्ते वेदग्रन्थानामेव प्रामुख्यं, स्मृत्यादीनां वेदद्वारा एव, श्रुतिद्वारा एव प्रामाण्यं, साक्षात् प्रामाण्यं नास्ति। परन्तु वेदतुल्यतया अन्या काचन
परंपरा प्रमाणत्वेन किञ्चित् विद्यते इत्युक्ते तत् तन्त्रमिति वक्तव्यं। तत्र तन्त्राणि बहुविधानि। तन्त्रमित्युक्ते जैनतन्त्रम् इत्यपि ते वदन्ति। जैनतन्त्रं बौद्धतन्त्रम् इत्यपि तेषां ग्रन्थानामपि मूलभूतग्रन्थानां तन्त्रमिति नाम्ना व्यपदेशः नाम विद्यते। प्रसिद्धिः नास्ति। तन्त्रमित्युक्ते केरळदेशे एव प्रसिद्धमिति तत्र उत्सर्गतः सर्वेपि चिन्तयन्ति, तथा न। एवञ्च वेदपरम्परा तन्त्रपरम्परा, तदर्थम् एकं वाक्यं विद्यते, वैदिकी तान्त्रिकी चेति द्विविधा श्रुतिकीर्तिता इति एकं वाक्यं विद्यते। वैदिकी श्रुतिः तान्त्रिकी श्रुतिः इति तस्य अभिप्रायः। तत्र तन्त्रपरम्परां यदि पश्यामः, सर्वाण्यपि तन्त्राणि वेदमूलानि इति न। कानिचन तन्त्राणि वेदविरुद्धानि सन्ति, कानिचन तन्त्राणि वेद अनुयायीनि सन्ति, तथा सन्ति। तत्र इदानीं मन्दिराणि सन्ति किल, इदानीं द्रविडदेशे मन्दिराणि सन्ति। मन्दिराणां मूलभूतप्रमाणग्रन्थाः के इति पृष्टे, विशिष्य तमिळ्नाडुप्रदेशे शैव तत्र प्रधानमतानि सन्ति। वैष्णवमतं, तद्वत् शाक्तमतं, तदनन्तरं शैवमतम् इत्येवं मतं। शङ्करभगवत्पादानां विषये वयं वदामः षण्मतस्थापनाचार्याः इति वदामः। षण्मतस्थापनाचार्याः इत्युक्ते मम अभिप्रायः, भगवत्पादैः एव षण्मतानि आविष्कृतानि इति न अर्थः, परन्तु तेषु mateषु वेदविरुद्धविषयाः अथवा सामाजिकविरुद्ध अंशाः आसन्। तेषाम् अंशानां विषयाणाम् उद्धरणपूर्वकं, शल्योद्धारः इति वयं वदामः किल, तेषां विषयाणां निराकरणपूर्वकं तेषां मतानां सम्यक्तया काचन शैली तावत् परम्परा स्थापिता, तावदेव। एवञ्च न केवलं षण्मतानि वयं वदामः, तत्र गाणापत्यम् इति वदामः, शैवमतम् इति वदामः, वैष्णवं शाक्तं, तदनन्तरं कौमारं सौरम् इति षण्मतानि। एतेषां न केवलम् एतानि षण्मतानि, अतीव बहूनि मतानि आसन्। तत्र सप्तमातृप्रधानकम् इति ग्रामादिषु यदि वयं द्रविडदेशे पश्यामः, सप्तमातॄणां मन्दिराणि दृश्यन्ते ग्रामेषु। तत्र शास्तुः आलयाः, शास्ता इति वयं वदामः किल, तमिळ्नाडुप्रदेशे एकैकस्मिन्नपि ग्रामे, ग्रामस्य बहिः शास्तुः कश्चन आलयः अवश्यं भवेत्। शास्तुः आलयस्य समीपे सप्तमातॄणाम् आलयः, सप्तमातरः अन्याः, सप्तकन्याः इति कन्यकानाम् आलयः अन्यः। एवं ग्रामपरिवारालयाः इति ग्रामीणदेवताः बहवः सन्ति। तथा एवञ्च भिन्नभिन्नमतानि आसन्। शङ्करभगवत्पादैः किं कृतम्, एतेषां षण्णाम् एव मतानां सामाजिकं प्रति, समाजहिताय एतानि एव मतानि सन्ति इति तेषां स्थापनं कृतम्। एवञ्च एतेषां भिन्नभिन्नप्रमाणानि, प्रमाणग्रन्थाः सन्ति। ते च ग्रन्थाः वैष्णवविषये यदि पश्यामः, तत्र वैष्णवे सम्प्रदायद्वयम् अस्ति। वैखानसः इति एकः सम्प्रदायः, पाञ्चरात्रागमः, वैखानसागमः इति आगमद्वयं प्रसिद्धतया दृश्यते। तत्र वैखानसागमः विद्यते किल, सः आगमः तत्र 100% श्रुत्यनुसारी एव सः आगमः। तत्र वैदिकपरम्परायां यथा वा सूत्रकाराः सन्ति, बौधायनः, तद्वत् आपस्तम्भः इत्येवं सूत्रकाराः सन्ति किल, तत्सदृशसूत्रकारः कश्चन आसीत्, स एव विखनसमहामुनिः इति। एवञ्च तेन मुनिना, तेन महर्षिणा, विखनस आचार्येण श्रुतिश्रौतकर्मणां विषयेपि ग्रन्थः रचितः, मन्दिरादिविषयेपि। एवञ्च वैदिकमार्गस्यापि तान्त्रिकमार्गस्यापि उभयोः कृते समानतया कश्चन ग्रन्थः रचितः, सः वैखानसागमः इति। तदागमे यदि पश्यामः, श्रौतकर्मणामपि विवरणं विद्यते, मन्दिरादि आगमिककर्मणामपि विवरणं विद्यते इति महत्त्वपूर्णं सः सम्प्रदायः वैखानसागमः।
तमिळ्नाडुप्रदेशे यदि पश्यामः केचन वैष्णव आलयाः वैखानस आगम अनुसारिणः, केचन आलयाः तावत् पाञ्चरात्र आगम अनुसारिणः। पाञ्चरात्र आगमं यदि पश्यामः, शैवागमाः इति वयं वदामः किल, शैवागमानां पाञ्चरात्र आगमानां च मध्ये अत्यन्तं तौल्यं विद्यते, सादृश्यं विद्यते। एते अपि ग्रन्थाः, पाञ्चरात्र आगमग्रन्थाः पद्यबद्धाः, पद्यरूपाः, शैवागमाः अपि पद्यरूपाः। वैखानसागमान् यदि पश्यामः तथा न, सूत्ररूपेण सन्ति ते आगमाः। किञ्च तत्र श्रौतकर्मणामपि अत्यन्तं प्रामुख्यं दृश्यते। तादृशप्रामुख्यं वैखानसागमेषु नास्ति। प्रामुख्यम् इति किमर्थं वदामि इत्युक्ते तत्र श्रौतकर्मणां विवरणं विद्यते। पाञ्चरात्रागमेषु वा शैवागमेषु वा केवलं तत्र उपासनामार्गः, वयं मार्गमिति सर्वेषां छात्राणां कृते अहं वदामि। यदि कर्म अनुरोधेन यदि विभागः कर्तव्यः तर्हि वयं तावत् कर्ममार्गः, तद्वत् उपासनामार्गः, भक्तिमार्गः, ज्ञानमार्गः, योगमार्गः इत्येवं वयं वदामः। कर्ममार्गः इत्युक्ते वेदोक्तकर्मणाम् अनुष्ठानं तदेव प्रधानं, तद्भिन्नतया किमपि नास्ति। वेदोक्तकर्माणि इत्युक्ते प्रातरारभ्य औपासनकरणम्, अग्निहोत्रकरणं, तद्वत् दर्शपूर्णमासादि इष्ट्यादि आचरणम् इत्येवं सोमयागः इत्येवं सर्वं विद्यते किल। एतानि सर्वाण्यपि श्रौतकर्माणि। सः मार्गः कर्ममार्गः इति अस्माभिः निर्दिश्यते। भक्तिमार्गः इत्युक्ते मूर्तिः, देवतायाः मूर्तिः विद्यते। यदि वस्तुतः मीमांसाम् अवलम्ब्य यदि वक्तव्यं, देवतायाः मूर्तिः एव नास्ति इति वक्तव्यं। तत्र वज्रहस्तः इत्युक्ते अपि वस्तुतः तस्य देवस्य हस्ते वज्रम् इति एकम् आयुधम् अस्ति, तस्य एवं मूर्तिः अस्ति इति न। मन्त्रः एव देवता। मन्त्रभिन्नतया देवतायाः किञ्चित् स्वरूपं स्वीकार्यम् इति निर्बन्धः नास्ति। तादृशपरम्परा अस्ति, तादृशसम्प्रदायः अस्ति। कुत्र? कर्ममार्गे। कर्ममार्गः इति वयं श्रौतमार्गं निर्दिशामः। तदतिरिच्य यदि पश्यामः, देवतायाः मूर्तिः विद्यते। वरुणः इत्युक्ते अस्मिन् सम्प्रदाये तत्र सः नक्रवाहनः, तस्य वाहनम् अस्ति मकरः वाहनः इत्येवं रीत्या तस्य एकः ध्यानश्लोकः विद्यते वरुणस्य कृते, मूर्तिः विद्यते। तादृशरीत्या तां मूर्तिं मनसि निधाय स्वेच्छया उपासनं, ग्रन्थम् अवलम्ब्य उपासनं न, स्वेच्छया। शङ्करभगवत्पादाः वदन्ति, तदर्थम् एकं भक्तम् उदाहृत्य वदन्ति, मार्गावर्तितपादुका पशुपतेः अङ्गस्य कूर्चायते, गण्डूषाम्बुनिषेवनं निषेचनं पुररिपोः दिव्याभिषेकायते, किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते, भक्तिः किं न करोति अहो वनचरः भक्तावतंसायते इति शङ्करभगवत्पादाः निर्दिशन्ति शिवानन्दलहर्यां। कण्णप्पः इति तस्य द्रविडदेशे नाम। सः तावत् वनेचरः आसीत्। किं करोति सः? अरण्ये किमपि शिवलिङ्गं दृष्टवान्। शिवलिङ्गस्य स्वरूपम् एतत्, तस्य लक्षणम् एतत् किमपि न ज्ञातवान् सः। एवञ्च एका मूर्तिः अस्ति, प्रायः तत्र शिवः वसति इति तस्य विश्वासः। स्वेच्छया सहं तस्य अभिषेकः कर्तव्यः इति किं कृतवान्? कालहस्ती समीपे सुवर्णमुखरी इति काचन नदी, तत्र किं ततः जलं स्वीकृतवान्। जलस्वीकरणार्थं पात्रं नास्ति, सो मुखे एव जलम् आनीतवान्। मुखे जलम् आनीय मुखात् यदि जलं निस्सरति तर्हि तस्य गण्डूषमिति नाम। तत्र गण्डूषजलेन अभिषिञ्चति, बहिः सिञ्चति। गण्डूषाम्बुनिषेवनं शिवः कथं भावयति? गङ्गाजलेन अभिषेकं मम कृतवान् इति सः तथा चिन्तयति। मार्गावर्तितपादुका पशुपतेरङ्गस्य कूर्चायते। सः वनेचरः इत्युक्ते तस्य पादुकाभ्यां साकमेव किल सः चरति। मार्गावर्तितपादुका अतीव कृशा विद्यते। तां पादुकां शिवलिङ्गस्य शिरसः उपरि सः निक्षिप्तवान्। शिवः किम् अचिन्तयत्? एतत् पादुका न, अपि तु
तत्र वैदिकाः कूर्चम् इति किञ्चित् निक्षिपन्ति किल, तादृशकूर्चसदृशमेतत् इति शिवः अचिन्तयत्। मार्गावर्तितपादुका पशुपतेः अङ्गस्य कूर्चायते, गण्डूषाम्बु निषेचनं पुररिपोः दिव्याभिषेकायते। दिव्याभिषेकं कृतवान् इति सः स्वीकृतवान्। शिवस्य निवेदनकाले मांसं निवेदितवान्। समीचीनमस्ति वा न वा इति तस्य संशयः। किञ्चित् भक्षणं कृत्वा आं सम्यक् अस्ति इति स्वयम् आस्वाद्य तदनन्तरं निवेदनं कृतवान्। किञ्चित् भक्षित मांस शेष कबलं शिवः कथं स्वीकृतवान्? नव्योपहारायते। उपहारः इति टिफन् इति वयं वदामः। नूतनं सुडसुड टिफन् इति वदामः किल, तथा नूतनं टिफन् इति तादृशरीत्या सः स्वीकृतवान्। कारणं किं? भक्तिः किं न करोति, तत्र दृढा भक्तिः। शैवागमे एवं विद्यते वा, वेदे एवं विद्यते वा, मांसस्य निवेदनं कर्तव्यं वा न वा, गण्डूषाम्बुजलेन अभिषेकः कर्तव्यो वा न वा, निषेधः अस्ति वा, तत्सर्वं न दृष्टवान्। मनसि भावनाविशेषः, तस्य भावनाविशेषस्य भक्तिः इति नाम स्वेच्छया कृतवान्। अस्याः पद्धतेः भक्तिमार्गः इति नाम। अवगतं वा? प्रथमं तावत् कर्ममार्गः, तदनन्तरं भक्तिमार्गः। उपासनामार्गः इत्युक्ते तथा न वयम् अस्माकं सर्वेषां तादृशदृढा भक्तिः इति वक्तुं न शक्नुमः। अतः वयं सर्वे किं कुर्मः? अस्माकं पूर्वजैः कथं पूजा कर्तव्या, शिवलिङ्गम् इत्युक्ते तस्य लक्षणं कथं स्यात्, मन्दिरम् इत्युक्ते मन्दिरस्य लक्षणं कथं स्यात्, अर्चकः कथं स्यात्, सः शुक्लवस्त्रधारी स्याद्वा अथवा विविधवर्णवस्त्रधारी स्याद्वा, शिखा स्याद्वा अथवा बद्धकेशी, शिखी वा बद्धकेशी वा इति अस्ति। शिखा इत्युक्ते किञ्चित् निक्षिप्यते किल, तत् शिखा इति तस्य नाम। बद्धकेशाः इत्युक्ते अस्मत्सदृशाः। वस्तुतः अस्माकं द्रविडदेशे सर्वेपि बद्धकेशाः एव, परन्तु इदानीं शिखिनः सञ्जाताः। उत्तरदेशे एव शिखिनः, अत्र तावत् दक्षिणदेशे वस्तु बद्धकेशाः, परन्तु सम्प्रदायभेदः इदानीम् आगतः भवतु। एवञ्च ग्रन्थेषु कथम् अस्ति वा इति विचिन्त्य तदनन्तरं यदि कर्तव्यं तदनुरोधेन तस्य मार्गस्य किं नाम? उपासनामार्गः इति नाम। ज्ञानमार्गः इत्युक्ते किमपि नास्ति तेषाम्। इदानीं ते तावत् ज्ञानेनैव तु कैवल्यम् इति वयं वदामः। तस्मिन् मार्गे ये सन्ति तेषां कर्ममार्ग अनुसरणम् अवश्यं कर्तव्यम् इति निर्बन्धः। स्वयं सर्वमपि विगलितं भवति। यथा वा अन्यचित्तः सन् कश्चन गच्छति, वस्त्रं तस्य शरीरात् यदि व्यपगच्छति सः न जानाति किल, तद्वत् कर्ममार्गः अपि तस्मात् अपसरति, तत्र भक्तिमार्गः अपि अपसरति, उपासनामार्गः अपि अपसरति। कदा अपसृतम् एतत् सर्वम् इति सः न जानाति। तादृशस्य किं नाम? तादृशमार्गस्य ज्ञानमार्गः। योगमार्गः इत्यपि अस्ति। तत्र यम नियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः इति वयं वदामः। 8 अङ्गानि इति वदामः। एतदनुरोधेन जीवनं वृत्तिः विद्यते किल, तस्य मार्गस्य योगमार्गः। अतिमार्गः इत्यपि कश्चन मार्गः अस्ति। एवञ्च अस्माकं भारतसंस्कृतिं यदि पश्यामः, सर्वाः अपि पद्धतयः सन्ति इति ज्ञेयं। तेषु सम्प्रदायेषु अस्माभिः इदानीं मन्दिरमधिकृत्य किञ्चित् द्रष्टव्यम् इति किञ्चिदिव एव वक्तुम् अहं शक्नोमि। मन्दिराणि सन्ति। द्रविडदेशे विद्यमानानां मन्दिराणां प्रमाणभूतग्रन्थाः प्रधानतया त्रयः इति मया उक्तं। वैखानस आगमाः, पाञ्चरात्र आगमाः, शैवागमाः। शैवागमान् यदि पश्यामः तत्रापि बहवः भेदाः सन्ति। तत्र विद्यास्थानानि इति वयं वदामः। अस्माकं प्रसिद्धिः किं विद्यते? तत्र शास्त्राणि एतावन्ति सन्ति। मुख्यतया न्यायशास्त्रं, तदनन्तरं कानादं पाणिनीयं च सर्वशास्त्रोपकारकम् इति शास्त्रद्वयं, तदनन्तरं पूर्वोत्तरमीमांसाद्वयं, साहित्यं, ज्योतिषम् इत्येवं प्रधानतया धर्मशास्त्रम् इत्येवं प्रधानतया कानिचन अन्ततो गत्वा 10 शास्त्राणि वयं जानीमः। परन्तु 14 विद्यास्थानानि इति तावत् एकः पक्षः, 18 विद्यास्थानानि एकः पक्षः। ततोपि अतिरिच्य यदि पश्यामः बहूनि विद्यास्थानानि सन्ति, बहूनि विद्यास्थानानि। तत्र शैवागमग्रन्थेषु यदि पश्यामः
वैखानस आगमः न निर्दिष्टः अत्र पाञ्चरात्र आगमाः बहुवारं निर्दिष्टाः शाक्तग्रन्थानां विषये पश्यामः यामळम् इति एकं शास्त्रं शाक्ते तावत् यामळम् उमायामळं रुद्रयामळं शक्तियामळम् इति ते ग्रन्थाः सन्ति तेषां प्रमाणत्वेन शैवम् यदि पश्यामः सिद्धान्तशैवं कापालिकशैवं कालामुखशैवं पाशुपतशैवम् इति प्रधानतया चतुर्विधशैवमतानि सन्ति एतेषु चतुर्विधशैवमतेषु सिद्धान्तः इति कश्चन किञ्चित् मतं शैव भारत तत्र तमिळ्नाडुप्रदेशे सिद्धान्तशैवागमाः तेषाम् आगमानां संख्या विद्यते 28 28 तत्र मूलभूत आगमाः इति मूलागमाः इति 28 आगमाः सन्ति आगमग्रन्थाः सन्ति ततः परं तावत् उपागमाः इति केचन सन्ति उपागमाः इति 200 उपागमाः सन्ति ततः परं यदि पश्यामः पद्धतिग्रन्थाः इति सन्ति वेदपरम्परां यदि पश्यामः वेदाः सन्ति वेदेषु तत्र मन्त्रभागः अथवा संहिता इति वदामः तत्र मन्त्राः एव भवेयुः तदनन्तरं ब्राह्मणभागः इति वयं वदामः तेषां मन्त्राणां विनियोगः कुत्र उपयोगः कुत्र कथनं कर्तव्यम् इति तदर्थं ब्राह्मणभागः इति अस्ति तदनन्तरम् आरण्यकभागः इति वदामः उपनिषद्भागः इति वदामः तत्र कर्मणां विषये यागादीनां विषये विषयाः तत्र प्रसृताः सन्ति तत्र प्रसृतानां विषयाणां सङ्कलनं कुर्वन्ति के महर्षयः तेषां महर्षीणां ग्रन्थानां नामानि सन्ति कल्पग्रन्थाः किं नाम कल्पग्रन्थाः तत्र चतुर्विधकल्पाः 3 कल्पाः अथवा 4 कल्पाः तत्र श्रौतसूत्रं तदनन्तरं धर्मसूत्रं गृह्यसूत्रं शुल्बसूत्रम् इति रीत्या वेदपरम्परायां यदि पश्यामः तत्र चतुर्विधसूत्राणां सङ्ग्रहः कल्पः बोधायनकल्पसूत्रम् आपस्तम्भकल्पसूत्रं यदि पश्यामः तत्र एतत् सर्वं भवेत् किं कुर्वन्ति एते महर्षयः आपस्तम्भः बोधायनः किं कुर्वन्ति एते इत्युक्ते वेदेषु तत्र प्रसृतानि कर्माणि सङ्गृह्य श्रौतसूत्राणि इति कुर्वन्ति वेदे तत्र प्रसृतान् धर्मान् सङ्गृह्य धर्मसूत्राणि कुर्वन्ति तत्र यः अनुष्ठाता विद्यते तस्य स्वकीयगृहे यद्यत् कर्तव्यं तत्सर्वं सङ्गृह्य गृह्यसूत्राणि निषेकादि श्मशानान्तम् इति निषेकप्रभृति श्मशानपर्यन्तं विद्यमानानि कर्माणि एते आचार्याः विवृण्वन्ति तथा अस्ति शुल्बसूत्राणि इति तावत् मानविषये वयं तावत् इदानीं परिमाणं इति वदामः किल तत्र स्केल् मेषर्मेण्ट् इति वदामः मेषर्मेण्ट् विषये अस्माकं ग्रन्थेषु बहवः विषयाः सन्ति मेषर्मेण्ट् विषये तावत् परमाणु मेषर्मेण्ट् कथं वा कर्तव्यम् एवञ्च तत्र ऊर्ध्वमानं किलोन्मानम् उन्मानम् इत्युक्ते ऊर्ध्वमानं परिमाणं तु सर्वतः परिमाणम् इत्युक्ते सर्वतः यत् मानं तत् परिमाणम् उन्मानं परिमाणं प्रमाणं निमानम् इत्येवं रीत्या मेषर्मेण्ट् विषये बहु अस्ति तत्रापि भेदः एकैकः अपि ऋषिः तावत् कालपरिमाणविषये अन्यथा वदति तत्र वस्तुपरिमाणविषये अन्यथा वदति एतेषु ग्रन्थेषु यदि पश्यामः अङ्गुलम् इति मूलभूतं तत्र देहलब्धाङ्गुलम् इत्येवं रीत्या शरीरम् आधारीकृत्य एकस्य अङ्गुलस्य गणनं कथं कर्तव्यं देहलब्धाङ्गुलम् इत्येवं रीत्या मानानि सन्ति मानविषये यत् उच्यते तदेव शुल्बसूत्रम् इति विद्यते शुल्बम् इति तत्र कुण्डादीनां किं निर्माणविषये तत्र रज्जुः विद्यते किल तद्विषये यद्यद् वक्तव्यं परिमाणादिविषये तत्सर्वं शुल्बसूत्रं किमर्थम् उदाहरणार्थं वदामः अस्माकं वैदिकपरम्परया साकं परिचयः विद्यते तान्त्रिकपरम्परया साकं स्वल्पः एव सम्बन्धः इति कृत्वा एतत् सर्वं वदामि अहं तद्वत् अत्र मूल आगमाः सन्ति उपागमाः सन्ति एतदुभयं तत्र प्रसृतान् विषयान् सङ्गृह्य
पद्धतिकाराः इति 18 पद्धतिकाराः। तैः बहवः ग्रन्थाः रचिताः। अत्र यदि पश्यामः, सूत्राणि सन्ति किल, बोधायनसूत्राणि, एतदतिरिच्य निबन्धग्रन्थाः इति उपलभ्यन्ते। निबन्धग्रन्थाः इत्युक्ते ततोपि अधस्तात् कुत्र धर्मसिन्धुः, निर्णयसिन्धुः, स्मृतिमुक्ताफलम्, एते ग्रन्थाः तावत् निबन्धग्रन्थाः इति उच्यन्ते। तद्वत् अत्रापि अत्र तान्त्रिकपरम्परायामपि निबन्धग्रन्थाः इति बहवः सन्ति। तत्र एकं ग्रन्थं तत्र कथयितुं सौकर्यं भवेत्, वक्तुं सौकर्यं भवेत् इति रीत्या अहं तं ग्रन्थं स्वीकृतवान्। शैवकालविवेकः इति कश्चन ग्रन्थः। तत्र शैवमन्दिरादिषु मम तावत् प्रधानविषयः शैवविषयः एव, अतः तद् आधारीकृत्य वदामि। द्रविडदेशे यदि पश्यामः, तस्य ग्रन्थस्य किञ्चित् वैशिष्ट्यं विद्यते। भिन्नभिन्नं वैशिष्ट्यम् इत्युक्ते तत्र भेदमूलकमेव किल, सर्वत्र वैशिष्ट्यं विद्यते। परन्तु सादृश्यमपि स्यात्। सादृश्यं विद्यते। सादृश्यम् इत्युक्ते एकस्मिन् अंशे सादृश्यं, सर्वांशेन सादृश्यम् इति न वक्तुं शक्नुमः। तत्सर्वम् अस्माभिः ज्ञेयं। तत्र शैव मन्दिरादीनां निर्माणविषये एकः श्लोकः उपलभ्यते। इदानीम् एकं मन्दिरम्, एकः आलयः निर्मातव्यः। तदर्थं किम् अपेक्ष्यते? स्थलम् अपेक्ष्यते, एका भूमिः अपेक्ष्यते। वयं किं कुर्मः? इदानीम् अस्माकं सर्वेषाम् एवं स्वभावः विद्यते। या भूमिः कस्यापि उपयुक्ता न भवति, व्यर्था भवति, विशिष्य नगरे यदि पश्यामः, यस्मिन् प्रदेशे सर्वेपि जनाः पुरुषमूत्रादि उत्सर्गं कुर्वन्ति, तस्य निषेधार्थं वयं किं कुर्मः? तत्र एकस्य विनायकालयस्य निर्माणं कुर्मः। तत् समीचीनं नास्ति। तथा न। भूपरीक्षा इति प्रथमम् एकः विषयः विद्यते। वदति, परीक्ष्य भूमिं प्रथमं तु देशिकः रसेन गन्धेन च वर्णतोऽपि च मृदा जलाद्येन निमित्ततोऽप्यथा शुभे तु कुर्यादपि शान्तिमादरात्। पश्यन्तु, आलयनिर्माणार्थं प्रथमं भूपरीक्षा कर्तव्या। प्रथमं किं कर्तव्या? का कर्तव्या? भूपरीक्षा कर्तव्या। भूमिपरीक्षा न क्लेशः नास्ति। न ಏನು ಸೌರಿ ಮಾತಾಡಿ ಕ್ಲೇಶः नास्ति। तत्र भूपरीक्षा कथं कर्तव्या? वयं किं वदामः? कथम् इत्युक्ते, तत्र यस्याः भूमेः मूल्यं न्यूनं विद्यते, सा भूमिः तावत् मन्दिरनिर्माणार्थं भवतु। तथा न वदति। सः किं वदति? 7 विषयान् वदति भूपरीक्षार्थं। प्रथमं तु रसेन, रसम् आधारीकृत्य भूपरीक्षा। गन्धेन, वासनाम् आधारीकृत्य भूपरीक्षा। वर्णतः, वर्णम् आधारीकृत्य। मृदम् आधारीकृत्य। जलाद्येन, जलम् आधारीकृत्य। निमित्ततोऽपि अथ, निमित्तम् आधारीकृत्य। एवं 7 अंशैः भूपरीक्षां कृत्वा यदि शुभं स्यात्, तदानीमेव भूमेः परिग्रहः इत्युक्ते तत्र अस्माकं कस्टडी मध्ये स्वीकारः इति वयं वदामः किल, तदेव परिग्रहः, भूपरिग्रहः इति तत् कर्तव्यं। तत् किम् इत्युक्ते, सः किञ्च भूमिमेव सः 12 भूमयः, 12 विधभूमयः इति तथा निर्दिशति। किं? शैवं ब्राह्मं तथा वास्तु। शैवभूमिः, ब्राह्मभूमिः, वैष्णवभूमिः, ऐन्द्रभूमिः, औक्षभूमिः, भौतिकभूमिः, आसुरभूमिः, पैशाचभूमिः, राक्षसभूमिः, वायव्यभूमिः, वारुणभूमिः, आग्नेयभूमिः इति 12 भूमयः सन्ति। भूप्रकारः 12 अस्ति इति सः निर्दिशति। कथम् इत्युक्ते किञ्चित् वदामि, सर्वं वक्तुम् अहं न प्रभवामि। तत्र शैवम्, एतत् सर्वं शैवागमेषु अस्ति। शैवागमग्रन्थानाम् अवलोकनम् अद्य कोऽपि न करोति। किं कारणं? यस्य ग्रन्थस्य महाभाष्यकारः वदति, व्याकरण अध्ययनार्थं कोऽपि नागच्छति इति सः क्लिश्यति महाभाष्यकारः। किं कारणम् इत्युक्ते, सः वदति, महाभाष्यकाराणां काले इत्युक्ते 2000 वर्षेभ्यः प्राक् सः वदति कश्चन वेदम् अधीतवान्,
शास्त्राध्ययनार्थम् आगच्छतु इति आहूते सः वदति किमर्थं व्याकरणाध्ययनेन किं भवति शब्दानां ज्ञानं भवति इति सः वदति न शब्दाः द्विविधाः सन्ति वैदिकशब्दाः लौकिकशब्दाः वेदः मया अधीतः वेद अध्ययनेन वैदिकान् शब्दान् अहं जानामि लौकिके साकं व्यवहारेण लौकिकशब्दान् अहं जानामि किमर्थम् अनर्थकं व्याकरणं वेदान्नो वेदात् नः वैदिकाः शब्दाः सिद्धा लोकाच्च लौकिकाः इति वदति अनर्थकं व्याकरणम् अतः किं करोति सः वार्तिककारः भाष्यकारः उभाभ्यामपि आरम्भवेलायाम् एव वार्तिककारः पञ्चप्रयोजनानि वदति वेदान्नो वैदिकाः शब्दाः वैदिके शब्दात् वेदाध्ययनात् वैदिकशब्दानां ज्ञानं भवति कदाचित् संशयः भवति संशये जाते संशयस्य दूरीकरणार्थं कोऽपि उपायः नास्ति व्याकरणं विना लोकप्रयोगेणापि शब्दप्रयोगे ज्ञातेपि संशयः भवेत् संशयदूरीकरणार्थं व्याकरणमेव उपायः अनर्थक तेभ्यः सुहृद् भूत्वा आचार्यः इदम् अन्वाचष्टे इमानि प्रयोजनानि अध्येयं च व्याकरणम् इति वदति रक्षा ऊहः आगमः लघु असन्देहः इति पञ्चप्रयोजनानि वदति वार्तिककारः त्रयोदशप्रयोजनानि सन्ति इति वदति भाष्यकारः तद्वत् सर्वे वयम् अद्य यदि अस्माकं विद्यया अर्थकरी च विद्या इदानीं विद्या कथमस्ति अर्थकरी च विद्या यस्याः विद्यायाः स्वायत्तीकरणेन अर्थप्राप्तिः भवेत् भाविकाले सा एव विद्या स्वायत्तीकर्तव्या इति तादृशमतिः एव भवति इदानीम् एतेषां ग्रन्थानाम् अध्ययनेन लोके एतेषाम् उपयोगः विनियोगः नास्ति अतः कोऽपि न अस्य अध्ययनं करोति परन्तु विषयः ज्ञेयः तत्र 12 भूमयः इति उक्तं किल तेषां परीक्षा कथं कर्तव्या इत्युक्ते कर्णिकार्जुनाश्वत्थ कपित्थ शोक धातकी स्थलारविन्द तुलसी दूर्वाभिर्वा तथा मही विष्णुक्रान्त्याकुकर्णेन इति एतेषां तरूणाम् एतेषां गुल्मादीनां लतादीनां यदि वृद्धिः भवति तर्हि सा भूमिः शैवभूमिः अवगतं वा वृक्षाणि आधारीकृत्य एतेषां वृक्षाणां यदि तत्र किं वृद्धिः भवति तर्हि सा भूमिः ब्राह्मभूमिः वैष्णवभूमिः इति एवं विभजनं करोति प्रथमं सा परीक्षा रसेन तदनन्तरं रसपरीक्षा वर्णेन रसपरीक्षा इत्युक्ते तावत् षड्विध तरूणां तत्र आरोहः कर्तव्यः वृक्षारोपः कर्तव्यः षड्विध तरूणां वृद्ध्यनन्तरम् उदाहरणार्थं यदि तत्र आम्रवृक्षः आरोप्यते तर्हि तत् आम्रं तावत् वस्तुतः आम्रस्य यः रसः सः पूर्णः स्यात् यदि कदलीवृक्षः आरोप्यते तस्य फलस्य पूर्णरसः स्यात् षण्णामपि रसानां प्राप्तिः यस्यां भूमौ भवति सा भूमिः उत्तमा अत एव पश्यन्तु सर्वेपि वेदादिकम् उक्त्वा प्राणप्रतिष्ठादिकं कुर्वन्ति तथापि सर्वेषु अपि मन्दिरेषु देवतानां सान्निध्यं पूर्णतया न अनुभूयते किल अस्माभिः किं कारणं स्यात् एतत् सर्वं कारणं स्यात् एवं च रसेन गन्धेन तत्र गन्धः एते गन्धाः भवेयुः वर्णतोऽपि च वर्णः यदि अयं वर्णः स्यात् तर्हि अयं ब्राह्मणभूमिः यदि अयं वर्णः तर्हि क्षत्रियभूमिः यदि एतादृशः तर्हि वैश्यभूमिः यदि एतादृशः तर्हि शूद्रभूमिः इति तत्र वर्णमाधारीकृत्य भूपरीक्षा रसेन गन्धेन वर्णतोऽपि च मृदा मृदा इत्युक्ते अतीव मुख्यः विषयः सैण्टिफिक् इति वदामः किल तत् पश्यन्तु प्रथमं भूमिखननं कर्तव्यं तस्य खननस्य परिमाणमपि उक्तं विद्यते एकहस्तपर्यन्तं द्विहस्तपर्यन्तं खननं कर्तव्यम् इति विस्तरेण तत्सर्वम् अहं न वदामि तत्र केवलं स्थालीपुलाकन्यायेन किञ्चित् अहम् उक्त्वा अग्रे सरामि अहं गच्छामि तत्र एतावत्पर्यन्तम् आवटं कृत्वा आवटम् इत्युक्ते पल्लम् इति वदामः किल तत् कृत्वा खननं कृत्वा तत्सर्वं ततः मृत् बहिः स्थापनीया किञ्चित् कालानन्तरं सा मृत् पुनः तत्र मृदा पूरणं कर्तव्यं पूरणीया सा तदानीं यदि अधिका मृत् बहिः अवशिष्टा भवति तर्हि उत्तमा भूमिः यदि मृत् तावत् समा विद्यते तर्हि मध्यमभूमिः
यदि तावत् अधः गर्तः विद्यते तर्हि अधमा भूमिः। पश्यन्तु, एतेन किं ज्ञायते? कियत्पर्यन्तं तत्र घनं विद्यते इति ज्ञातुं पारयामः। यदि कश्चन प्रदेशः बहोः कालात् जनैः सञ्चारितः विद्यते तर्हि सः प्रदेशः कथं भवति? अतीव घनशब्देन वयं वदामः किल, घनिष्ठः भवेत्। एवञ्च ततः यदि मृत् बहिः वयं प्रसारयामः तर्हि अवशिष्टमेव भवेत्। तादृशरीत्या मृदा परीक्षा कर्तव्या, जलपरीक्षा इति। पुनः तत्र किं कर्तव्यम्? अवटं कृत्वा तत्र जलं निक्षेपणीयं। किञ्चित् कालानन्तरं तत्र एकं पुष्पं स्थापनीयं। तत्र आवर्तः दक्षिणावर्तः यदि भवति तर्हि शुभा भूमिः, यदि वामावर्तः भवति तर्हि अशुभा भूमिः। एवं रीत्या किम् एतत् जलाद्येन निमित्ततोपि निमित्तं यदा तावत् गच्छामः तदानीं शुभध्वनिः आगच्छति, एवञ्च निमित्तं समीचीनं विद्यते। एवं रीत्या परीक्ष्य भूमिं प्रथमं तु देशिकः रसेन गन्धेन च वर्णतोऽपि च मृदा जलाद्येन निमित्ततोऽप्यथा शुभे अशुभे तु यदि अशुभं स्यात् तर्हि कुर्यादपि शान्तिमादरात्। एवं शान्तिं कृत्वा एव एतत् सर्वं किमित्युच्यते? भूपरीक्षा इति उच्यते। तत्र किञ्चित् किञ्चित् वदामि अहं। या च गोबि तदनन्तरं ततः पूर्वं किं वक्तव्यं, किं कर्तव्यं? गवां चारणं कर्तव्यं। कानिचन दिनानि तत्र गोवासः कारणीयः। गोवासेन गवां मूत्रादि विसर्गः तत्र स्यात्, पुरुषादि गोमयादि विसर्गः कर्तव्यः। तेन किं स्यात्? सा भूमिः शुद्धा स्यात्। तद्वदति या च गोभिश्चरं भुक्त्वा, गवां चरणं भोजनं स्यात् भुक्त्वा भूर्ग्राह्या वत्सरोर्ध्वतः, एकवत्सरपर्यन्तं गोवासः तत्र कर्तव्यः। अनूपजाङ्गलसाधारणभेदेन त्रैविध्यं तत्र तत्सर्वं श्वेता रक्ता तथा पीता कृष्णा भूः ब्राह्मणादयः मोक्षदा ब्राह्मणा भूमिः जयदा क्षत्रिया मता तथैव। इदमेव कारणं, यदि तद्मन्दिरं गच्छामः तर्हि अस्माकं विजयप्राप्तिः भवति। यदि एतद् मन्दिरं गच्छामः तर्हि मोक्षप्राप्तिः भवति। मोक्षदा ब्राह्मणा वैश्या भूमिस्तु धनदा। यदि धनम् अपेक्षते तर्हि तिरुपतिं प्रति गन्तव्यमिति वदामः, प्रायः एतत् स्यात् तत्र। वैश्यदा भूमिस्तु धनदा वृषला पुत्रदायिनी। पुत्रप्राप्त्यर्थम् एतत् क्षेत्रं गन्तव्यमिति वदामः। रसैः तिक्ता च कटुका चैव कषाया लवणाम्लका मधुरा षड्रसोपेता सर्वसम्पत्करी धरा। गन्धैः परीक्षणं। पुन्नाग जाति पुष्पाब्ज धान्य पाटल गन्धकैः पशुगन्धयुता श्रेष्ठा सर्वबीजप्ररोहिणी। मया उक्तं किल, विविधबीजानाम् आरोपणेन, वृक्षारोपः इति वयं वदामः, बीजारोपणेन सर्वविधबीजानां वृद्धिः यदि भवति। किं कारणम् इत्युक्ते, इदानीं वयं काफ़ी इति वदामः, तद्बीजं यदि अस्माकं तञ्जावूरुप्रदेशे निक्षिपामः तर्हि वृद्धिः न भवति। परन्तु यस्यां भूमौ विविधबीजानां वृद्धिः भवति सा उत्तमा। तत्र पशुगन्धयुता श्रेष्ठा सर्वबीजप्ररोहिणी मध्वाज्य गुणगन्धा च। कुत्रचित् गच्छामः, समीचीनवासना गन्धः आगच्छति, मधुगन्धः, आज्यगन्धः, गुणगन्धः, तैलासृग्गन्धिका च या, असृग्गन्धः, मांसगन्धः, रक्तगन्धः, शवनीपेक्षुगन्धा च साधरा निन्दिता, सा धरा निन्दिता बुधैः। एतत् सर्वं किञ्चिदिव वदामि अहं। मृदा परीक्षणं जानुमात्रं, जानुपर्यन्तम् अवगच्छन्ति इति अहं विश्वसिमि। अवगमः अस्ति किल, पूर्वं विषयः मया उक्तः, इदानीं प्रमाणं वदामि। जानुमात्रां खनेत् भूमिं तन्मृदा आपूर्य चावटम् उत्तमा त्वधिका भूमिः तत्समाचेत्तु मध्यमा न्यूना वर्ज्या प्रयत्नेन इति शास्त्रविदो विदुः। एतत् सैन्स् एव किल, विज्ञानमेव किल। कुत्र विद्यते? अस्मिन् पुस्तकालये विद्यते। कोऽपि जानाति वा? न जानाति। तत् शेल्फ् विद्यते किल, कोऽपि तत्र नैव गच्छति। एतत् सर्वं तत्र विद्यते। जलेन परीक्षणं सपुष्पकुम्भतोयेन पूर्यमाने अवटे सति शस्तं प्रदक्षिणावर्तम् उदकं शान्तबुद्बुदं। शान्तबुद्बुदं, बुद्बुदः इति वयं वदामः किल, इदानीं द्रविड बबल्स् इति वदामः किल,
सदा यदि बबल्स् स्यात् तर्हि उत्तमं नास्ति। बबल्स् शान्तं भवेत्। किं कारणमिति जानन्ति वा? यदि तत्र अधस्तात् रन्ध्राः भवेयुः तर्हि बबल्स् भवेयुः। यदि रन्ध्रं स्यात् तर्हि तदुपरि यदि मन्दिरनिर्माणं कुर्मः कदाचित् अधः पतति किल। एतत् सैन्स् एव किल, एतत् किं, परन्तु विज्ञानम् इति नाम्ना न निवेदितं तावदेव। पश्यन्तु, पुनः पठामि अहं। शस्तं प्रदक्षिणावर्तम् एवम् अस्माकं परम्परा विद्यते। तत्र अस्माकं श्मशानं विद्यते किल, श्मशानविषये वदन्ति दक्षिणाप्रवणां भूमिम् इत्युक्ते तत्र यदि तर्पणं कुर्मः जलं तावत् दक्षिणां दिशं प्रति गच्छेत्। दक्षिणाप्रवणां, प्रवणशब्दस्य पल्लम् इति एवं रीत्या स्लाण्टिङ्ग् इति वदामः किल। दक्षिणाप्रवणां दक्षिणाप्रवणां भूमिं श्मशानविषये। देवकार्यविषये उत्तराप्रवणां भूमिम्, उत्तराप्रवणं स्थलम् इति आगच्छति। एवञ्च कदाचित् समा भूमिः स्यात्, तथा निर्देशः अस्ति। तत्र सपुष्पकुम्भतोयेन आपूर्यमाने अवटे सति शस्तं प्रदक्षिणावर्तम् उदकं शान्तबुद्बुदं, बुद्बुदं बबल्स् न भवेयुः। उत्तानपुष्पकं श्रेष्ठं न तु अधोमुखपुष्पकं। पश्यन्तु, यदि पुष्पमस्ति, यदि किमपि रन्ध्रं न स्यात् तर्हि उत्तानं पुष्पं तावत् ऊर्ध्वमुखमेव भवेत्। यदि रन्ध्रादिकं यदि स्यात् स्वयम् अधोमुखं भवति। सैन्स् एव किल एतत्। उत्तानपुष्पकं श्रेष्ठं न त्वधोमुखपुष्पकम्। आदिशब्देन बीजैरपि परीक्षणं। केषाञ्चित् बीजानां तत्र झटिति यदि आरोहः भवति तर्हि उत्तमा। सर्षपानां तिलानां वा च उक्तानाम् अंकुराः भुवि त्रिरात्रेण प्रजायन्ते। सर्षपानाम् उत्पत्तिः त्रिरात्रेण भवेत्। त्रिरात्रेण प्रजायन्ते यस्यां सा शुभदा मही। एवञ्च तदनन्तरं किं कर्तव्यं? दक्षिणेन तु पादेन कुट्टयेत् अस्त्रमुच्चरन्। अन्य निमित्तपरीक्षा। तत्र दक्षिणपादेन अयम् अर्चकः कुट्टनं कुर्यात्। तत्र उद्घट्टनम् इति वदामः। यदि तेन समीचीनः शब्दः आगच्छति तर्हि उत्तमा भूमिः। दक्षिणेन तु पादेन कुट्टयेत् अस्त्रमुच्चरन्। कुट्टने यदि सा भूमिः गम्भीरा नदति स्थिरा। एतेषां शब्दानाम् अस्माकं परिचयः एव नास्ति। वस्तुतः अस्माकं व्यवहारे एतेषां शब्दानां प्रयोगः अपेक्ष्यते। एवञ्च एतेषां ग्रन्थानां, भारतादीनां, रामायणग्रन्थादीनां वयं किं कुर्मः? शास्त्रग्रन्थान् एव वयं पठामः। तत्र परिमितशब्दानामेव प्रयोगः अस्ति। विषयः गभीरः भवेत् परन्तु शब्दाः परिमिताः। परन्तु रामायण, महाभारत, पुराणादिग्रन्थानां पठनेन विविध वोकाबुलरी इति वदामः किल, तेषां वृद्धिः भवति। भवतु सङ्ग्राह्या सा। तदनन्तरं पूर्वोत्तरप्लवा श्रेष्ठा, मध्यमा सर्वतः प्लवा, सापि ग्राह्या गृहादौ तु सा च उद्बणगुणान्विता। गृहविषये अन्यथा विद्यते, मन्दिरविषये अन्यथा विद्यते। उत्तरप्राक्प्लवना, उदक्प्लवना इत्येवं श्रेष्ठा इति उच्यते। तं देशं समनुप्राप्य प्रणम्य च महेश्वरं दिव्यान्तरिक्षभौमानि निमित्तानि उपलक्षयेत्। तत्र दिव्यनिमित्तं कथं विद्यते? निमित्तमिति वदामः। निमित्तमिति बहुविधं विद्यते। शास्त्रेषु अपि निमित्तपरीक्षा विद्यते। विद्युद्विषये अपि निमित्तपरीक्षा विद्यते। एकः काशिकायाम् एकः श्लोकः विद्यते किल, किं निमित्तार्थम् एकः श्लोकः विद्यते। इत्युक्ते विद्युत् विद्यते किल, विद्युतः वर्णः यदि एतादृशः तर्हि अस्मिन् वर्षे सस्यवृद्धिः भवेत् इति एकः श्लोकः। निमित्तं तावत् सर्वत्र विद्यते। निमित्तम् इति अन्यत्, शकुनम् इति अन्यत् इत्येवं भेदः विद्यते। निमित्तपरीक्षां कृत्वा तदनन्तरं किं कर्तव्यं? शल्योद्धारः। भूमिः समीचीना विद्यते परन्तु भूमेः अधस्तात् किं किं विद्यते अस्माभिः द्रष्टव्यं। शल्यम् इति शब्दस्य कण्टकं, तद्वत् किम् अस्थि इत्येतत् सर्वं शल्यम् इति शब्देन उच्यते। यत् न अपेक्ष्यते तत्सर्वं शल्यम्। एवञ्च भूमिखननं कृत्वा तत्र विद्यमानशल्यानाम् उद्धारः स्वीकृत्य अन्यत्र स्थापनं। तेन भूमिः किं कारणम् इत्युक्ते तत्र प्रायः 500 वर्षेभ्यः प्राक् सा भूमिः श्मशानं कदाचित् स्यात्, एवं किल।
अतः यदि श्मशानं तर्हि अधस्तात् इदानीं कीळडि इति वदामः तन्मध्ये एकं नगरमेव अस्ति इति वयं पश्यामः। तत्सदृशं यदि स्यात् तेषाम् अनपेक्षितवस्तूनां दूरीकरणमेव शल्योद्धारः इति अस्मिन् ग्रन्थे विद्यते। तदर्थं होमादिकं विद्यते। एवं सर्वं विद्यते शैवागमेषु। तत्र कामिकागमः इति कामिकागमपूर्वभागः इति कश्चन। तम् आगमं यदि पश्यामः सर्वेपि विषयाः मन्दिरनिर्माणसम्बद्धाः एव। अतः तद्विषये तदाधारीकृत्य किञ्चित् अहं ग्रन्थरीत्या एव अहं वदन् अस्मि। यदि भवतां श्रद्धा विद्यते, यदि अपेक्षा विद्यते, तत्र अस्माकं पुस्तकालयं गत्वा कामिकागमः पूर्वभागः इति तं ग्रन्थं स्वीकृत्य पठितुं वयं भवन्तः शक्नुवन्ति इति वदामि। तत्र तन्त्रशब्दस्य अर्थः शास्त्रग्रन्थान् यदि वयं पश्यामः एकं स्वल्पं विषयम् आधारीकृत्य गहन अध्ययनं भवेत्। परन्तु तन्त्रग्रन्थानि इति मया उक्तं किल, अस्माकं भारतीयसंस्कृतेः आधारभूतविषयाः कुत्र सन्ति इत्युक्ते तन्त्रग्रन्थेषु एव। तन्त्रग्रन्थान् यदि पश्यामः तत्र किमर्थं तन्त्रमिति नाम तद्वदति तनोति विपुलान् अर्थान् तत्त्वमन्त्रसमाश्रितान् त्राणं च कुरुते यस्मात् तन्त्रमित्यभिधीयते। रक्षणं करोति। भारतीयसंस्कारे ये बहवः विषयाः प्रसिद्धाः तनोति विपुलान् अर्थान्, बहुविधान् अर्थान्। उदाहरणार्थम् अग्रहारः इति वयं वदामः किल, अग्रहारस्य किं लक्षणं? मङ्गलम् इति वदामः। शृण्वन्तु भवन्तः, मङ्गलम् अस्मिन् प्रदेशे तमिळ्नाडुप्रदेशे चतुर्वेदिमङ्गलम् इति नाम्ना बहूनि सन्ति। एवञ्च मङ्गलं नाम एतत् किं? मङ्गलम् इत्युक्ते कस्यचित् भूप्रदेशस्य ब्राह्मणनिवासयोग्यस्य भूप्रदेशस्य स्थितिः यदि एवं स्यात् तर्हि तस्य मङ्गलम् इति नाम। अग्रहारः इत्युक्ते तस्य लक्षणम् अन्यथा। कुब्जम् इति वदन्ति, नगरम् इति वदन्ति। एतत् सर्वं कुत्र अस्ति? शैवागमेषु एतत् सर्वम् अस्ति। नगरं कीदृशं स्यात्? नगरस्य लक्षणं किम्? अत्र द्रष्टुं शक्नुमः। अग्रहारस्य लक्षणं किम्? अत्र द्रष्टुं शक्नुमः। भवन्तः सर्वेपि किं जानन्ति? संस्कृतज्ञाः इति कारणात् अहं वदामि। तत्र सामान्यः एव विषयः। अग्रहारशब्दस्य कः अर्थः? कोऽपि वक्तुं शक्नोति वा? कोऽपि छात्रः? अग्रहारः कः अर्थः? किम्? अग्रहारः इति प्रथमः, अग्रम् इति प्रथमः, अग्रहारः तमिळ् जनाः एव जानन्ति। वदतु। सत्यम्। अन्यः कापि वक्तुं शक्नोति वा? स्त्री काचन केरळाप्रदेशात् याः आगतवत्यः स्त्रियः अग्रहारः किं न कः अर्थः? ये सर्वेपि संस्कृतज्ञाः किल, ज्ञेयम् अस्माभिः। भवतु, तव नाम किं? श्रुतिप्रिया। कस्मात् प्रदेशात् आगतवती? काञ्चीपुरात्। भवतु, अस्मिन् प्रदेशे अग्रहारः इति अस्ति। सर्वेपि किं चिन्तयन्ति? ब्राह्मणानां वासः यत्र अस्ति सः अग्रहारः। तथा नास्ति। ब्राह्मणाः नगरे न वसन्ति वा? ग्रामे न वसन्ति वा? तथा न। अग्रहारस्य एवं लक्षणमस्ति। तत्र हारः इति शब्दः विद्यते किल, हारः इति नाम कः अर्थः? अत्र हारः नाम कः? इदानीं माला इति वदामः किल, मालायाः हारः इति नाम किल, सः अर्थः न। निवासः इत्यपि अर्थः नास्ति। हारः शब्दस्य निवासः इति अर्थः नास्ति। एवं अग्रहारशब्दे हारशब्दस्य एवं विवरणं, हरेः अयं हारः, हरस्य अयं हारः। हरिः नाम विष्णुः, हरः नाम शिवः। हरेः अयं विष्णोः यः आलयः अस्ति सः हारः। हरः नाम शिवः, शिवस्य आलयः अपि हारः। इदानीं हारशब्दस्य कः अर्थः? शिवालयः, तद्वत् विष्णुवालयः। हरेः अयं हारः, हरस्य अयं हारः। यस्मिन् प्रदेशे अग्रे अथवा अग्रयोः हारौ यस्य सः अग्रहारः। यस्य आवासस्थानस्य अग्रयोः उभयोः अपि प्रदेशयोः हारौ, एकत्र शिवालयः एकत्र विष्णुवालयः, तादृशप्रदेशस्य किं नाम? अग्रहारः। अवगतं वा?
कुत्र स्यात् इत्युक्ते यदि एकं ग्रामं अग्रहारग्रामं स्वीकुर्मः, मध्यप्रदेशे विष्णोः आलयः भवेत्, उभयत्र तत्र गृहश्रेणिः, गृहमाला इति वदामः, मालिका इति वदामः, गृहमालिका भवेत् उभयत्र, उभयोः पार्श्वयोः मध्ये विष्णु आलयः। यदि पूर्वाभिमुखः विष्णु आलयः भवेत्, आन्तं यदि गच्छामः, वामपार्श्वे ईशान्यां दिशि एकः शिवालयः भवेत्। एवञ्च सम्पूर्णस्य प्रदेशस्य एकस्मिन् अग्रे हारः विष्णु आलयः, अन्यत्र तावत् शिवालयः। एवञ्च अग्रयोः यस्य आवासस्य, यस्य प्रदेशस्य अग्रयोः, उभयोः अग्रयोः हारौ शिवालयः विष्णुआलयः इति एतौ स्तः, सः प्रदेशः अग्रहारः। तत्र के वसेयुः? ब्राह्मणः एव वसेयुः। किमर्थं? तत्र वैश्वदेवादिप्रकरणे तत्र प्रातः विष्णोः प्राधान्यं विद्यते, सायङ्काले वा अन्यत्र तत्र शिवस्य प्राधान्यं विद्यते इति उभयोः कृते उभयत्र देवालयद्वयं निर्मितं विद्यते। सा अन्या रीतिः। इदानीं काञ्चीपुरं वरदराजस्य मन्दिरमिति पश्यामः, मध्ये अस्ति विष्णु आलयः, ब्राह्मणाः परितः सन्ति। काञ्चीपुरम् एकाम्बर आलयमिति, एवञ्च सः अग्रहारः नास्ति, तथापि जनाः किं वदन्ति, तत्र सन्निधिवीथ्यां ब्राह्मणाः सन्ति इति कृत्वा सोऽपि अग्रहारः इति वदन्ति। तथा नास्ति। अवगतं वा? एतत् सर्वं कुत्र विद्यते इत्युक्ते शैवागमेषु विद्यते। अस्माकं भारतदेशस्य, विशिष्य तमिळ्नाडुप्रदेशस्य नगरनिर्माणं, ग्रामनिर्माणं, कुब्जनिर्माणं, अग्रहारनिर्माणं, मङ्गलनिर्माणम्, एतत् सर्वं कथम् इति अत्र विद्यते। एवञ्च तन्त्रशब्दस्य अर्थः मया वर्णितः। तदनन्तरं प्रथमं किम् इत्युक्ते मया भूपरीक्षा इति उक्तं किल, तत्र भूपरीक्षा एव शैवागमेषु, कामिकागमे अपि तथा एव अस्ति। भूपरीक्षा कृत्वा भूमि परिग्रहः किञ्चिदिव तत्र यथावकाशं विशदतया विस्तरेण वक्तुम् अहं किञ्चिदिव उद्युक्तोऽस्मि। तत्र प्रथमं कालपरीक्षा इति विद्यते, भूपरीक्षा यथा वा 12 विधा भूमिः विद्यते इति शैवकालविवेके उक्तं, तद्वत् प्रशैवागमेषु तथैव उक्तं। प्रथमं प्रवेशबलिः इति एका पूजा क्रियते। एवञ्च तत्र प्रवेशं कुर्मः। प्रवेशकाले तस्मिन् बहवः भूतप्रेतपिशाचादयः भवेयुः। तेषाम् इदानीं वयं किं कुर्मः, इदानीं नगरादिषु तमिळ் குடிசை மாற்று வாரியத்து என்ன பேர், இங்கிலீஷில் என்ன பேர், குடிசை इदानीं तावत् अस्माकं नगरादिषु यदि वीथ्यादिषु वीथीपार्श्वे यदि केचन निर्धनाः पुरुषाः भवेयुः, तेषां निष्कासनं स्वयमेव न कुर्वन्ति। किम् एन्क्रोच्मेण्ट् एव तद् दूरीकरणार्थं किं कुर्युः, तदर्थम् एकं डिपार्ट्मेण्ट् विद्यते। ते किं कुर्युः, एतेषां सर्वेषाम् अन्यत्र आवासं परिकल्प्य तदनन्तरमेव एतेषां निष्कासनं कुर्युः, स्वेच्छया निष्कासनं न कुर्युः। तादृशपरिपाटी अत्र विद्यते। प्रवेशबलिः इति तत्र किं वदन्ति, एते भूमौ वसन्तोद्य भूमिं गृह्णामि वास्तुने इति एकः मन्त्रः। एते सर्वेपि भूतप्रेतपिशाचादयः एतं स्थानं त्यक्त्वा अन्यत्र गच्छन्तु, वनप्रदेशं गच्छन्तु, समुद्रतीरं गच्छन्तु, तत्र किं नदीतीरं गच्छन्तु, वन अग्रं गच्छन्तु। तेषां तावत् सर्वेषां स्थानं दत्वा तदनन्तरं स्वीकुर्वन्ति। तस्य कर्मणः प्रवेशबलिः इति नाम। तदनन्तरं भूपरिग्रहः, कस्टडी मध्ये स्वीकरणं विद्यते किल, तदर्थं भूपरिग्रहः इति एकः क्रमः उक्तः। किमर्थम् एतत् इत्युक्ते स्वेच्छया किमपि न कर्तव्यम्, एन्क्रोच्मेण्ट् न कर्तव्यम् इति अस्माकं संस्कृतिः विद्यते। अर्बन् डेवलप्मेण्ट् इति एकं डिपार्ट्मेण्ट् विद्यते, तत्र एतत् सर्वं कुर्वन्ति। अस्मिन् वास्तुनि वर्धस्व धनधान्येन मेदिनि उत्तमं वीर्यमास्थाय नमस्तेस्तु शिवा भव। पश्यन्तु, भूमि प्रार्थना कुर्वन्ति। एवञ्च या भूमिः कुत्रापि उपयुक्ता न भवति तस्याः विनियोगः मन्दिरार्थं न, सद्भूमेः विनियोगः कर्तव्यः इति भूकर्षणविधिः। प्रथमं भूमिकर्षणं कर्तव्यं,
तदर्थं वृषभद्वयम् आधारीकृत्य भूमेः कर्षणं कर्तव्यं, तत्र बीजानाम् आवापः कर्तव्यः। कर्षणेन किं भवति, शल्योद्धारः इति मया संक्षेपेण उक्तं। तदनन्तरं सर्वेषां निराकरणम्। अनन्तरं किं कर्तव्यं, शङ्कुस्थापनं। शङ्कु इति एकः शब्दः इदानीम् अस्माकं द्रविडदेशे विद्यते। मुळैकुच्चि इति वयं वदामः। शङ्कु इति कथम् इत्युक्ते, गवां बन्धनार्थं, तत्र गो तावत् रज्ज्वा बद्धा विद्यते किल, तस्याः रज्ज्वाः बन्धनार्थम् एकं काष्ठं भवेत् ग्रामादिषु। तत् काष्ठं भूमौ निक्षिप्तं स्यात्, तस्मिन् काष्ठे तावत् रज्जुबन्धनं कुर्वन्ति किल, तादृशकाष्ठस्य किं नाम, शङ्कुः, प्रथमककारः शङ्कुः इति नाम। किमर्थम् अस्य उपयोगः इत्युक्ते, तत्र दिग्निर्णयार्थं, दिक् निर्णयः इत्युक्ते वास्तविकप्राची दिक् का, वास्तविकप्रतीची दिक् का इति तत् परीक्षार्थं शङ्कुस्थापनम्। एवञ्च एकां भूमिं स्वीकृत्य चतुरस्रं कल्पयेत्। चतुरस्रभूमि मध्यस्थानं स्वीकृत्य तत्र शङ्कुस्थापनं कर्तव्यं। तस्मात् शङ्कुसकाशात् परितः स्वल्प शङ्कुकाष्ठानि स्थापयन्ति। तत्र रज्ज्वा तेषां सर्वेषामपि शङ्कूनां बन्धनं कुर्वन्ति। अवगतं वा? षण्मासपर्यन्तं परीक्षां कुर्वन्ति। तत्र वयं चित्तिरै विषुपुण्यकालः इति वदामः। तत्र चैत्रविषुः, तद्वत् तुलाविषुः इति वदामः। तत्र अनयोः विषुशब्दस्य कः अर्थः जानाति वा कोऽपि? केरळीयाः जानन्ति किल। विषु किं नाम? विषुपुण्यकालः इति वदामः किल, किं कः अर्थः भवतु? विषुपुण्यकाले यस्मिन् दिने रात्रिकालः तद्वत् दिवाकालः उभयोः साम्यं विद्यते। साम्यम् इत्युक्ते रात्रिकालः अपि 12 hours स्यात्, तदनन्तरं दिवाकालः अपि 12 hours स्यात्। समरात्रिं दिवे काले इति विद्यते किल अमरकोशः। समरात्रिं दिवः इत्युक्ते रात्रिकालः दिवाकालः इति कालद्वयमपि समः स्यात्। उभयत्र का होरा, 30 होराः भवेयुः। तादृशदिनमेव किमित्युच्यते, विषुपुण्यकालः। तस्मिन् काले सूर्यः साक्षात् पूर्वस्यां दिशि एव उदेति, साक्षात् पश्चिमायां दिशि एव सः किं विलयं याति सः। एवञ्च तस्मिन् दिने रेखा पतति किल, रज्जुः तत्र स्थापिता विद्यते, तत्र छाया पतति किल, तां छायां स्वीकरोति, सा एव छाया प्राचीना रेखा। एवञ्च दिग्निर्णयार्थं शङ्कुस्थापनम् इति। अवगतं वा? इदानीम् अस्माकं समीपे किम् अस्ति, एकं मीटर् विद्यते किल, तद् आधारीकृत्य झटिति वयं निर्णयामः। तथा नास्ति, तस्मिन् काले शङ्कुस्थापनम् आवश्यकम् आसीत्। तदनन्तरं मानोपकरणविधिः इति, इतः परं किं कर्तव्यं, तत्र मन्दिरस्य निर्माणं कर्तव्यं। मन्दिरनिर्माणार्थं मानदण्डस्य अपेक्षा विद्यते। मानं बहुविधं मानं विद्यते इति कारणात् मया श्रौतपरम्परायां किमुक्तं, शुल्बशास्त्रमिति किञ्चित् उक्तं। तद्वत् शैवागमेषु एतदपि अन्तर्भूतं विद्यते, मानोपकरणविधिः इति। तदनन्तरं पदविन्यासः, तत्र किं टेम्पल् मैनेज्मेण्ट् इति कृत्वा तदर्थमेव एतत् सर्वं वदन्नस्मि अहं। यदि एका भूमिः स्वीक्रियते, तत्र सा भूमिः तत्र 64 पदैः सा विभजनीया। 64 एकः प्रकारः 64, अन्यः प्रकारः 81, 81 पदानि 64 पदानि अवगम्यते वा? तदर्थं किं कर्तव्यम् इत्युक्ते, 9 रेखाः कल्पनीयाः। 9 रेखाः पश्चात् तत्र प्राचीन पश्चात् प्रदेशात् प्राक्पर्यन्तं 9 रेखाः, दक्षिणादिशः उत्तरां दिशं प्रति 9 रेखाः। तेन कति पदानि भवेयुः? 8 पदानि भवेयुः। यदि सर्वत्र 8 इत्युक्ते कति मिलित्वा? 64, 64 अवगम्यते वा? एवञ्च 64 पदानि अवगम्यते वा? दोषः अस्ति वा? तप्पु सोल्लिय नानु सरि, ओके। अयम् एका रीतिः। अन्या रीतिः का इत्युक्ते, तत्र 10 रेखाः कल्पनीयाः। 10 रेखाः यदि कल्प्यन्ते तर्हि कति पदानि भवेयुः? 9 पदानि भवेयुः। मिलित्वा 81 पदानि। अवगतं वा? एवं रीत्या पदानि कल्पयित्वा
तत्र प्रथमं यदि 64 पदानि तत्र प्रथमं तावत् एकं पदं तस्य परितः 8 पदानि तस्य परितः 16 पदानि एवं रीत्या कति भवेयुः चत्वारि आवरणानि अवगच्छन्ति वा स्वयं मनसि एव एतत् सर्वं ग्राह्यं मध्यम् एकं पदं परितः एकम् आवरणं तद्रीत्या 4 आवरणानि कति आवरणानि 4 तत्र मध्यं पदं विद्यते किल तदेव ब्रह्मपदं किं नाम ब्रह्मपदं तत्र एव आलयादिषु प्राचीन आलयादिषु यदि पश्यामः शिवालयः अथवा विष्णु आलयः यदि पश्यामः मन्दिरस्य मध्यप्रदेशे गर्भगृहं भवेत् किं कारणम् इत्युक्ते मध्यप्रदेशः इत्युक्ते सा भूमिः एकस्मिन् पक्षे 64 विभक्ता एकस्मिन् पक्षे 81 विभक्ता तत्र मध्यं स्थानं विद्यते किल तदेव गर्भगृहार्थं कल्पितं तस्य परितः आवरणानि भवेयुः प्रथमावरणं द्वितीयावरणं तस्य वयं किं वदामः तत्र प्राकारः इति वयं वदामः प्रथमप्राकारः द्वितीयप्राकारः तेषां नामानि सन्ति अवगच्छन्तु नामानि सन्ति प्रथमप्राकारः तस्य तावत् अन्तर्मण्डलम् इति नाम किं नाम अन्तर्मण्डलं द्वितीयप्राकारस्य अन्तर्हारः तृतीयस्य मध्यहारः चतुर्थस्य मर्यादा मर्यादा इति नाम पञ्चमप्राकारस्य महामर्यादा एवञ्च पञ्चप्राकाराः प्रधानतया शैव वैष्णवागमेषु एवमेव अस्ति पाञ्चरात्रागमे अपि एवमेव अस्ति शैवागमेषु एवमेव अस्ति अवगतं वा एतत् एवं तस्य किं नाम इत्युक्ते पदविन्यासविधिः स्केच् कुर्मः किल इदानीं वयं किं टोपो स्केच् इति वयं वदामः टोपो स्केच् वदामः तत्सर्वं कृत्वा तदनन्तरमेव गृहनिर्माणं कुर्वन्ति तत् स्थाने पदविन्यासः तदनन्तरं सूत्रनिर्माणं प्राचीनकाले सूत्राणि शुल्बसूत्रमिति मया उक्तं किल शुल्बम् इति नाम्ना तद्वत् सूत्राणि आधारीकृत्य एव इदानीं वयं किं कुर्मः तत्र किमपि पेन्सिल् इत्यादिकं स्वीकृत्य चिह्नं लक्ष्म कुर्मः लक्ष्म इति नाम तस्य लक्ष्म कुर्मः प्राचीनकाले कथं कुर्वन्तः आसन् इत्युक्ते सूत्रम् अतीव स्वल्पं स्यात् सूत्रं यदि अतीव घनपूर्णं स्यात् तर्हि सूत्रमेव स्थानं गृह्णीयात् अवगच्छन्तु यदि 9 सूत्राणि सूत्रमेव यदि बृहत् भवेत् तर्हि सूत्रमेव मिलित्वा एकं पदं स्वीकुर्यात् अतः सूत्रं स्वल्पं स्यात् सूत्रनिर्माणं कथं कर्तव्यम् इति तदर्थमपि एकं प्रकरणं विद्यते सूत्रनिर्माणं तदनन्तरं वास्तुदेवबलिः एकं मन्दिरं कथं निर्मातव्यम् इति अहं वदन्नस्मि एतानि 64 पदानि सन्ति किल एकैकस्मिन् पदे एकः देवः वसति तेषां देवानां वास्तुदेवाः तत्र प्रधानतया ब्रह्मा चतुर्मुखब्रह्मा अस्ति तस्य परितः मरीचिः विवस्वान् धराधरः इत्येवं रीत्या 4 मरीचिः विवस्वान् धराधरः गन्धर्वः किमपि नाम विस्मृतं मया एवम् अस्ति तदनन्तरम् आपः आपवत्सः मरीचिः इन्द्रः इन्द्रदासः रुद्रः रुद्रदासः इति देवाः बहवः देवाः एकैकस्मिन्नपि पदे इंद्र ईशानादारभ्य ईशान पर्जन्य जयंत माहेन्द्रादित्य सत्यक भ्रंशान्तरिक्षाग्निः पूषा पूष विधातृगृहक्षत यम गंधर्व परितः भवेयुः यदि एवं कल्पयामः प्राच्यां दिशि ईशान कोणम् आरभ्य ईशान पर्जन्य जयंत माहेन्द्र आदित्य सत्यक भ्रंश अंतरिक्ष अग्नि पूष विधातृ गृहक्षत यम गंधर्व भृंगराज मृगराज दौवारिक सुग्रीव पुष्पदंत वरुण असुर इति एवं रीत्या परितः अष्टौ देवाः भवेयुः मध्ये केचन देवाः एतेषां तत्र एवं गृहविषये अस्ति पुरतः यदि अष्टौ सन्ति अस्मिन् प्रदेशे एव द्वारं कर्तव्यं गृहक्षतम् इति एकं पदं तस्मिन् क्षते तस्मिन् स्थाने यदि द्वारनिर्माणं कुर्मः गृहस्य क्षतं भवति क्षीणता भवति अवगम्यते वा अत्र वासस्थानं स्यात् अत्र शयनस्थानं स्यात् एतत् सर्वं शैवागमेषु अस्य किं नाम अस्य वास्तुदेवबलिः तेषां बलिः देयः इति अस्ति तदनन्तरं ग्रामादिलक्षणं ग्रामः इति मया इदानीम् उक्तं तत्र विप्रैः विद्वद्भिः आभोग्यं मंगलं चेति कीर्तितं मंगलं नाम अग्रहारः तदेवोक्तं विप्रेन्द्राः कामिकाह्वये
तदनन्तरं विप्रैः अथ अन्यैर्वर्णैर्वा भोग्यो ग्रामः उदाहृतः। ग्रामः इत्युक्ते तत्र विप्राः अपि भवितुमर्हन्ति, सर्वेपि भवितुमर्हन्ति। प्राचीन एकनिर्माणं ग्रामं प्रधानतया अग्रहारविषये तावत् कोणे एव आलयद्वयं, नगरग्रामे तावत् मध्ये देवालयः, परितः तस्य किञ्चित् नाम विद्यते, तस्य किञ्चित् नाम विद्यते नाराचवीथी। किं नाम? नाराचवीथी इति नाम। तस्त तावत् एते एव भवितुमर्हन्ति। द्रविडभाषायामपि तस्य नाराचसन्धु नाम इन्नु व्यवहारத்தில் சொல்லிட்டு இருக்கோம். नाराचवीथी नाराचसन्धु तत्र इत्युक्ते एकस्मिन्नेव पार्श्वे गृहाणि भवेयुः, अन्यस्मिन् पार्श्वे किं भवेत्? देवालयस्य भित्तिः भवेत्। तत्र ब्राह्मणाः ये पूजादिकं कैङ्कर्यं कुर्वन्ति ते एव भवेयुः। माडवीधि, माडवीधि इत्युक्ते तत्र उभयत्र गृहाणि भवेयुः। नाराचवीधि अन्यत् किमपि मडविळागं, मडविळागम् इति द्रविडभाषायां नाम। मडविळागं नाम यत्र तावत् एकस्मिन् पार्श्वे आलयस्य भित्तिः विद्यते, अन्यस्मिन् पार्श्वे गृहादीनि सन्ति, तस्य किं नाम? मडविळागम् इति। यत्र उभयत्र गृहादीनि गृहम् अस्ति तत्र देवः यदि गच्छति तर्हि तस्य माडवीथि इति एवम् अस्ति। वीथयः तत्र आलयात् बहिः अपि श्रीरङ्गम् यदि पश्यामः, गोपुरात् बहिः वीथयः भवेयुः। तद्वत् मथुरायामपि तथैव, मीनाक्षीमन्दिरं मधुरै, तत्रापि एवं पश्यामः। तत्र गोपुरमस्ति किल, तस्य परिमाणं विद्यते। मया पञ्चप्राकाराः उक्ताः, एकैकस्यापि प्राकारस्य प्रतिद्वारं तु गोपुरं, प्रतिद्वारं यदि तावत् एकः प्राकारः, प्राकारसूचनार्थम् एका भित्तिः, भित्तेः बहिः आगमनार्थम् एकं द्वारं, द्वारस्य उपरि गोपुरं, प्रतिद्वारं तु गोपुरं। कदाचित् कुत्रचित् यदि पश्यामः एकस्मिन्नेव पार्श्वे गोपुरद्वयं भवेत्। मीनाक्षीमन्दिरं यदि पश्यामः, पूर्वस्यामेव दिशि सुन्दरेश शिवस्य कृते एकं द्वारम्, एकं गोपुरं, मीनाक्ष्याः कृते एकं गोपुरं, तद्वत् वयं पश्यामः. अन्यत् ஒரு இந்த ஈரோட்டில் ஒரு சிவாலயம் விஷ்ணுலாம் சேர்ந்துருக்கு, அது என்ன கோயில்? அது கொடுமுடி, கொடுமுடி इति एकः। तत्र यदि पश्यामः शिवस्य कृते एकं गोपुरं, विष्णुआलयस्य कृते एकं ब्रह्मणः कृते एकं गोपुरं, प्रतिद्वारं तु गोपुरं। गोपुरस्य परिमाणं विद्यते। प्रथमप्राकारे गोपुरस्य परिमाणम् एवं स्यात्। तस्तेष गोपुरम् इति सामान्यनाम, विशेषनाम विद्यते। एवं परिमाणं स्यात्, एवं आकृतिः स्यात्, एवं विस्तारः स्यात्, एतत् सर्वं विद्यते। एवञ्च एते विषयाः ग्रामादिलक्षणविधिः इति एकत्र उक्तं। विस्तार आयामः, मन्दिरनिर्माणार्थं विस्तारः कथं स्यात्, आयामः कथं स्यात् इति तद्विषये आयादिलक्षणम्। आयादि इति एकः मुख्यः विषयः। तत्र षण्णां विषयाणां गणनं कृत्वा आयादि यदि अस्माकं कर्तुः कृते यदि शुभं स्यात् तदानीमेव मन्दिरनिर्माणं कर्तव्यम् इति आयादि। आयं व्ययं च योनिं च इति षड्विषयाः सन्ति। आयपरिमाणं किं, तदनन्तरं व्ययपरिमाणं किं, योनिः इति कश्चन विद्यते अंशः, सः कः, नक्षत्रम् इति विद्यते। एतस्य सर्वस्यापि गणनं कृत्वा संख्या यदि इयम् आगच्छति तर्हि साधुः इत्येवमस्ति आयादि इति। नक्षत्रचक्रविधिः, दण्डिकादिविधिः, वीथीद्वारादिमानम्। इदानीं पश्यन्तु, काशीं यदि पश्यामः, काश्यां यदि अतीव किं स्वल्पा वीथिः विद्यते, तत्र अन्नपूर्णामन्दिरं प्रति यदि गन्तव्यं तर्हि अतीव स्वल्पा, एकस्मिन् मार्गे एकः एव गन्तुं शक्नोति। एवञ्च वीथि इत्युक्ते वीथिमानं कथं स्यात् इति तद्विषये उक्तं विद्यते। ग्रामादिदेवतास्थानविधिः, यदि एकः ग्रामः शिवालयः, इदं तावत् शैवागमरीत्या, पाञ्चरात्र आगमम् यदि पश्यामः तत्र अन्यथा भवेत्। एवञ्च एकस्मिन् ग्रामः इत्युक्ते तत्र काः मूर्तयः भवेयुः, कश्चन विषयः। इदानीं कथम् अस्ति इत्युक्ते, ग्रामः अस्ति, ग्रामात् सुदूरे श्मशानमस्ति, एवं पुरा आसीत्। इदानीं स्थितिः का जाता इत्युक्ते, ग्रामस्य वृद्धिः जाता। वृद्धिः कियत्पर्यन्तं? श्मशानपर्यन्तं वृद्धिः जाता। श्मशानम् अतिरिच्य ग्रामवृद्धिः। तर्हि इदानीं श्मशानं कुत्र अस्ति? गृहस्य समीपे श्मशानं, बेसन्नगर् इति तत्र अस्ति। गृहाणां मध्ये एव श्मशानमेव अस्ति। केरले
गृहे एव अस्ति। भवतु, केवलं तथा परिहासार्थं न वदामि। तत्र एते देवाः ग्रामे भवेयुः, एते देवाः ग्रामात् बहिः भवेयुः इति वदति। पश्यन्तु, करि कामपुरारिस्तु कालारिस्तु एवमादयः उग्रास्तु मूर्तयः प्रोक्ताः शेषाः शान्ताः उदाहृताः। कालारिः, शिवस्य कालारिः इति, कालः नाम यमस्य किं दण्डनं कृतवान् किल, सः कालारिः, कामारिः, पुरारिः, एते उग्रमूर्तयः। एते कुत्र भवेयुः? ग्रामात् बहिः भवेयुः। इदानीं पश्यामः, ते अपि अन्तः एव सन्ति। किं कारणं? ग्रामस्य वृद्धिः जाता, नगरस्य वृद्धिः जाता। विष्णुविषये विद्यते विश्वरूपं नृसिंहं च वटशायिनमेव च जामदग्न्यं च जानीयातु उग्रं वैष्णवविग्रहम्। एतत् सर्वम् उग्रं वैष्णवविग्रहं जानीयात् इति वदति। परन्तु इदानीं यदि पश्यामः, इदानीं नरसिंहमूर्तिः यत् शोलिङ्गपुरं बहिः एव अस्ति वस्तुतः। अन्यत् शेट्टिपुण्यमा हयग्रीवरा सिंहपेरुमाळ् कोविल् इति वदामः, तद् बहिः एव वस्तुतः। परन्तु तन्मध्ये वयं गतवन्तः இல்லையா? அன்றைக்கி ஒரு காலத்தில் யாத்திரை பண்ணி தான் வெளியில் வந்திருக்கணும், வந்துடுது. விஸ்வரூப விஷ்ணு வந்திருக்கு. நிருசிம்ஹம் ச வட்டசாயினமேவச்ச, வட்டசாயிய உக்ரன்னு சொல்லியிருக்கு. வட்டசாயினமேவச்ச ஜாமதக்ஞம் ச ஜானியாத்து உக்ரம் வைஷ்ணவ விக்கிரகம் கிராமாதேஹே பாஹ்யதேசே தூ காணனாதோ பிரகீர்த்திதாக ரௌத்ரானாமிஹ தேவானாம் ஸ்தாபனே என்ச रौद्रमूर्तीनां स्थापने शुभं फलं न भवति। किं कर्तव्यं न? तदर्थं सः वदति तस्य पुरतः तडागस्थापनं कर्तव्यं। तद्वदति रुद्रमूर्तिस्थिता चेत्तु ग्रामादौ तु तदग्रके शान्तिमूर्तिप्रतिष्ठां कुर्यात्। अत एव कुत्रचित् शैवे यदि पश्यामः, काळीविग्रहः विद्यते, तस्याः पुरतः साक्षात् विनायकः भवेत्। किं वदन्ति? विनायकः स्वकीयपुत्रः इति कृत्वा तस्य दर्शनेन अस्य उग्रत्वं शान्तं भवति इति वदन्ति। तद्वदति एवं रीत्या रुद्र शान्तिमूर्तिप्रतिष्ठां तु कारयेत् देशिकोत्तमः। आमां, परन्तु तत्र मूर्तिः शिवलिङ्गमेव अस्ति, एतादृशस्वरूपं नास्ति, तत्र शिवः एव अस्ति. ஆமாம், அப்படியா? இருக்கலாம், அதுவும் இருக்கலாம், அந்த ஸ்தல புராணத்தில் இருக்கலாம் ஒருவேளை. इदानीं तावत् तटाकं कारयेद्वापि तेन शान्तिर्विधीयते। अवगतं वा? एते मुख्यविषयाः। द्विजसङ्ख्याविधिः, यदि एतावान् यदि अग्रहारः तर्हि द्विजानां संख्या इयं, यदि मङ्गलं तर्हि द्विजानां संख्या इयं, संख्या अपि उक्ता विद्यते। ग्रामादिविन्यासविधिः, तदनन्तरं ग्रामस्य कस्मिन् स्थाने किं किं स्यात्, ग्रामस्य रजकगृहं कुत्र स्यात्, रक्षक पोलीस् स्टेशन् कुत्र स्यात्, न्यायालयः कुत्र स्यात्, एतत् सर्वम् उक्तं भवति। पूजकानां गृहं कुत्र भवति? इदानीं पूजकाः किं रैल् यानेन आगत्य पूजां कृत्वा गच्छन्ति, बस् यानेन आगत्य पूजां कृत्वा गच्छन्ति? वदति देवालयस्य पार्श्वे तु पूजकानां गृहं भवेत् इति विद्यते। एवञ्च बाह्ये पैशाचिके शस्ता रुद्रो मोटी च मातरः, मया उक्तं बहूनि मतानि इति उक्तं किल। मोटी इति कस्याश्चन देवतायाः आराधनं बहोः कालात् पूर्वं वयं वदामः, अमरकोशे पठामः। चामुण्डा इति, चण्डामुण्डा कर्ममोटी तु चामुण्डा, चर्ममुण्डा तु चर्चिका इति आगच्छति। मोटी इति कस्याश्चन देवतायाः आराधनं बहुकालात् पूर्वम् आसीत्, इदानीं नष्टं। तत्र शास्तुः आलयः पैशाचपदे, मया उक्तं किल, वास्तु पदविन्यासः। प्रथमपदस्य ब्रह्मपदम् इति नाम, परितः विद्यमान अष्टपदानां देवपदानि इति नाम, तत्परितः विद्यमानपदानां मानुषपदानि इति नाम, तत्परितः विद्यमानपदानाम् आसुरपदानि, तत्परितः पैशाचपदानि। एवञ्च ग्रामस्य पैशाचपदेषु शास्तुः आलयः स्यात्, रुद्र आलयः स्यात्, मोटी आलयः स्यात्, मातरः। इदानीं पश्यामः, मातरालयः कुत्र अस्ति? ग्रामस्य बहिः अस्ति। एवञ्च तदर्थम् एतत् अन्येषां वास्तुदेवानां पदपै त्यजामि अहं। ग्रामादि अङ्गस्थापनम्। अन्यत् पश्यन्तु, ग्रामस्य परितः इदानीं वयं ईको फ्रेण्ड्लि इति वारं वारं वदामः।
तद्वदति ग्रामस्य परितः एते वृक्षाः आरोपणीयाः इति 8 वृक्षान् वदति। श्लेष्मातकं वटं चापि कटकं चापि उदुम्बरम् आरग्वधं तथा अश्वत्थं निम्बं प्लक्षं च वर्धयेत्। प्रदक्षिणक्रमादेतान् ईशानादि 8 दिक्ष्वपि वृक्षाः स्थाप्याः मुख्यान् विषयान् अहं वदामि। एते विषयाः अस्माकं संस्कृतिरक्षकाः, परन्तु ज्ञातुम् अस्माकम् अवकाशः एव नास्ति। अस्माकं वयं पश्यन्तु, अष्टाङ्गहृदयम् एकः ग्रन्थः विद्यते किल, तत्र दिनचर्याध्यायः, तत्र पश्यन्तु चैत्यवृक्षः इति एकं नाम। किं नाम? चैत्यवृक्षः। कोपि तमिழில் ஒரு பழமொழி உண்டு, படித்தவன் பாட்டை கெடுத்தான் எழுதினவன் ஏட்டம் கெடுத்தான்னு. ஒரு गायकः तावत् कृतिं दूषितवान्, लेखकः तावत् तत्र विद्यमान ग्रन्थं दूषितवान् इति। படித்தவன் பாட்டை கெடுத்தான், எழுதினவன் வந்து ஏட்ட கெடுத்தான்। चैत्यग्रन्थः इति नाम विद्यते। एते सर्वेपि कोऽपि शास्त्रज्ञः किं कृतवान्, संस्कृतज्ञः शैत्यवृक्षः इति लिखितवान्। चैत्यशब्दः विद्यते, अयं तावत् किं तावत् तत्र शीतप्रदाः सन्ति वृक्षाः, अस्य ज्ञानं तावत् पर्यन्तमेव। चैत्यवृक्षः इति तत्र अष्टाङ्गहृदयं स्वीकृत्य पश्यन्तु, चिताशब्दं प्रकृतित्वेन आधारीकृत्य चितासम्बद्धवृक्षाः चैत्याः इति व्याख्यानं कुर्वन्ति। तत्र पिशाचादि योग्यवृक्षाः व्याख्यानं पश्यन्तु एकवारं। இது கிராமம் இந்த மந்திரம்லாம் பண்ணுவா இல்லையா, அவன் என்ன பண்ணுவா, பிசாசை பிடிச்சிட்டு கொஞ்சம் முடியை எடுத்து அங்கே முடியை வந்து ஆணி அடித்து அங்கே சுற்றி வச்சுருவா. அது மாதிரியான மரங்களுக்கு சைத்திய விருட்சங்கள்னு எங்கே இருக்குன்னா அஷ்டாங்க ஹிருதயத்தில் நீங்கள் எடுத்து பாருங்க, தினச்சரியாத்தியாயத்தில் வியாக்கியானத்தில் போட்டிருக்கா. பார்த்துட்டு சார்கிட்ட கன்ஃபார்ம் பண்ணணும் நீங்கள். சைவாகமத்தில் என்ன சொல்லிருக்குன்னா, இந்த 8 மரங்களுக்கு சைத்திய விருட்சங்கள்னு சம்ஞா சப்தமாக சொல்கிறது. நிறைய சப்தங்கள் शास्त्रेषु वयं शास्त्रकाराः अन्यथा व्यवहरन्ति, परन्तु संस्कृति बोधकाः ग्रन्थाः अन्यत्। उदाहरणार्थं वारं वारं वदामि, मण्डपशब्दः विद्यते किल, शास्त्रज्ञाः किं वदन्ति, मण्डप इति वदन्ति। तत्र मण्डशब्दस्य क्षीरस्य उपरि कठिनरूपेण यः अंशः विद्यते, वयं तावत् एड् इति वदामः, अथवा कञ्जी इति वदामः, स एव मण्डः इति। मण्डं पिबति इति मण्डपः। एवञ्च तस्य तत्र योगार्थः तावत् अप्रसिद्धः विद्यते। एवञ्च वस्तुतः तत् किम् अस्माभिः ज्ञेयं, रूढ्या एव अर्थः एवं किल। सर्वेपि शास्त्रज्ञाः एतदेव जानन्ति, एतदेव वदन्ति, परन्तु शिल्पग्रन्थः कश्चन विद्यते, तस्य नाम न स्मरामि, वदामि अहं। शिल्पग्रन्थः आरम्भे एव मण्डपलक्षणमिति, तत्र किं वदन्ति, सोऽपि शब्दः कुत्रचित् मण्टपः इति विद्यते, कुत्रचित् मण्डपः इति विद्यते। वयं सर्वेपि शास्त्रज्ञाः मण्डपः इत्येव वदामः। तन्त्रग्रन्थेषु मण्टप इति प्रथमटकारः श्रूयते। तत्र शिल्पग्रन्थे किं वदन्ति, न अयं शब्दः तावत् यौगिकः इति, योगरूढः वदतु अथवा यौगिकः भवतु, अनर्थकः केवलरूढः मास्तु इति। किं वदन्ति, मडिभूषायाम् इति एकः धातुः विद्यते किल, एवञ्च मण्डशब्दस्य भूषणम् इत्यर्थः। भूषणं रक्षति, यदि भूषणं किञ्चित् तत्र स्थापयामः, भवनविशेषे स्थापयामः, तद् रक्षितं भवति। एवञ्च सः मण्डपशब्दं तावत् शुद्ध यौगिकत्वेन अथवा योगरूढत्वेन स्वीकरोति। एवमस्ति, இது நிறைய விஷயங்கள் நம்ம பார்க்கணும். भवतु तत्र वृक्षाः स्थाप्याः बहिर्वास्तौ चैत्यवृक्षाः भवन्त्यमि, चैत्य इति शब्दः। तदनन्तरं गर्भन्यासः, ಇದು ரொம்ப ಮುಖ್ಯமானது. गर्भन्यासः इत्युक्ते एकां फेलकां पेटिकां कुर्वन्ति, एका पेटिकां तावत् तत्र रजतेन, स्वर्णेन, ताम्रेण, केनापि लोहेन ते कुर्वन्ति। तस्यां पेटिकायां बहूनि कोष्ठानि भवेयुः अथवा कोष्ठाः भवेयुः। 25 कोष्ठाः, 25 कोष्ठानि किमपि भवतु, तत्र तावत् एतद् वस्तु निक्षेपणीयम् इत्येवत्, एतानि धान्यानि निक्षेपणीयानि, एते वर्णाः, अकारः, इकारः, उकारः इति वर्णन्यासः कर्तव्यः। तदनन्तरं एताः ओषधयः स्थापनीयाः इति, धान्यं, ओषधिः, लोहः, रसाः इति बहुविधानि वस्तूनि निर्दिशति। तत्सर्वं स्थापयित्वा स्वकीयजात्यनुरोधेन चिह्नं स्थापनीयम् इति। ब्राह्मणः मन्दिरं करोति तर्हि तत्र स्रुवः, दण्डः, कमण्डलुः, अक्षसूत्रं, किमपि स्वकीयजात्यनुरोधेन। यदि क्षत्रियः मन्दिरनिर्माणं करोति
तर्हि धनुः बाणः असिः इत्येतत् सर्वं रजतेन अथवा स्वर्णेन कृत्वा तत्र स्थापनीयं। यदि तत्र कृषकः तर्हि सः किं कुर्यात्, तत्र कृषियन्त्रं वृषभद्वयं गौः इत्येतत् सर्वं सः स्थापयेत्। यदि वैश्यः तर्हि तुलाभारम् एतत् सर्वं स्थापयित्वा तां पेटिकां, फेला इति शब्दः, मञ्जूषा इति वयं वदामः किल, तां पेटिकाम् एकस्मिन् शुभे दिने मन्दिरस्य कस्मिंश्चित् स्थाने स्थापनीयं। भूमेः अधः स्थापनीयम्, अथवा कवाटः विद्यते किल तत्र स्थापयेत्, अथवा उपरि प्रदेशः विद्यते तत्र स्थापयेत्। अस्य किं नाम, फेलास्थापनम् इति नाम, अथवा गर्भस्थापनं। गर्भः इत्युक्ते 9 तत्र घटाः, क्षुद्रघटाः 9 भवेयुः। एकैकस्मिन्नपि घटे 9 रत्नानि स्थापयित्वा अष्टसु दिक्षु सः स्थापयेत्। तदेव इदानीं वयं किं वदामः, பொக்கிஷம் கிடச்சிடுது, வீடை தோண்டினோன்னா நமக்கு என்ன கிடச்சிது, புதையல் கிடச்சிது, பொக்கிஷம் கிடச்சிதுன்றோமே, இதுதான் கர்ப்பன்யாசகான்னு பேர். அந்த கர்ப்பன்யாசம் பண்ணாதான், यदि गर्भन्यासं कुर्मः तदानीमेव स्त्रीणां गर्भप्रसक्तिः भवति इति वदति, तथा गर्भन्यासः उच्यते। अस्य फेलास्थापनम् इत्यपि नाम। इतः परं किं कर्तव्यं, तत्र ग्रामगृहविन्यासः, ग्रामादिषु गृहस्य निर्माणं, गृहं को अदो निगे तेरिञ्जिकणुम। तत्र कुत्रचित् ग्रामे यदि पश्यामः, गृहं तावत् वैष्णवग्रामे, इदानीं वैष्णवग्रामः एव प्रायः रक्षितः भवेत्, शैवग्रामाः नष्टाः, तत्र सम्पूर्णतया गृहाणि भवेयुः। इत्युक्ते उपरितनप्रदेशः अनुस्यूततया भवेत्। तत्र 10 गृहाणां कृते एकमेव उपरितनं भवेत् अनुस्यूततया। गृहं तावत् भिन्नभिन्नं स्यात्, तादृशरीत्या गृहनिर्माणम्। उदाहरणार्थं पळ्ळयार्पट्टि यदि भवन्तः गच्छन्ति, तत्र विनायकमन्दिरस्य समीपे अर्चकानां कृते गृहाणि, तत्र 5 मया दृष्टम् अथवा 6 दृष्टमिति चिन्तये, 6 दृष्टानि इति। अनुस्यूततया उपरितलप्रदेशः भवेत्, परन्तु गृहं भिन्नं स्यात्। तथा यदि भवेत् तदानीम् आशौचः अन्यथा, आशौचम् अन्यथा। यदि भिन्नं स्यात् तदानीम् आशौचम् अन्यथा। अवगच्छन्ति वा? यदि अनुस्यूततया भवति तर्हि यदि एकस्मिन् गृहे आशौचं, तर्हि एतावत् संख्याकानां गृहाणाम् आशौचम् इति एवं रीत्या व्यवस्था विद्यते। एतत् सर्वं ग्रामगृहविन्यासविधिपटलः इति, तत्सर्वम् अहं त्यजामि। तदनन्तरं शालालक्षणं, समापयामि अहं। शालालक्षणं, शालाशब्दः द्रविडभाषायां शाला इत्युक्ते वीथि इति नाम्ना अर्थे विद्यते, परन्तु संस्कृतभाषायां शाला इत्युक्ते एकस्य भवनस्य अथवा एकस्य स्थलस्य तावत् शाला इति नाम विद्यते। तत्र आनुकूल्यं, यदि एकं मन्दिरं निर्मीयते, कस्य अनुकूलं स्यात् तत् नक्षत्रम् इत्युक्ते यजमानस्य जन्मर्क्षेण अनुकूलं यथा भवेत्। यः यजमानः तस्य नक्षत्रेण अनुकूलं स्यात् तथा परीक्ष्य कर्तव्यम्। अथवा ग्रामस्य कृते एकं नक्षत्रं, तदपि परीक्ष्य बहुधा सर्वानुकूल्यं तस्मात् गुणाधिकं ग्राह्यम् अल्पदोषं यथा भवेत् इति नाम, तथा परीक्ष्य कर्तव्यं नामनक्षत्रं तु वा इति, ग्रामनक्षत्रं यजमाननक्षत्रं नामनक्षत्रं वा ग्राह्यम् इति वदति। तदनन्तरं तावत् के वृक्षाः निर्माणार्थं शिलासङ्ग्रहणं, एतत् सर्वं शैवागमेषु विद्यते। इत्युक्ते निर्माणार्थं शिलायाः ग्रहणं कर्तव्यं, तत्र दारूणां ग्रहणं कर्तव्यं, केषां दारूणां ग्रहणं कर्तव्यं, केषां ग्रहणं न कर्तव्यं। शिलानां विषये स्त्रीशिला, पुंशिला, नपुंसकशिला, स्त्रीशिला परीक्षा कथं कर्तव्या, यदि स्त्रीशिला कुत्र उपयोगः कर्तव्यः, यदि पुंशिला कुत्र उपयोगः कर्तव्यः इति एतत् सर्वं विद्यते। तदनन्तरं गृहनिर्माणविषये किं कुत्र स्यात्, पूर्वस्यां दिशि भोजन आलयः स्यात्, आग्नेयां दिशि महानसः स्यात्, दक्षिणस्यां दिशि शयनगृहं स्यात्, नैऋत्यां दिशि आयुधस्थानं स्यात्। पुरातनकाले स्त्रीणां प्रसवः कुत्र आसीत् इत्युक्ते गृहे एव प्रसवः आसीत्। तदर्थं किं गृहम् इत्युक्ते नैऋत्यां दिशि एकं प्रकोष्ठम् आसीत्, तत्र एव प्रसवादिकम् आसीत्। एतत् सर्वम् अस्मिन् प्रकरणे उच्यते। तदनन्तरं तावत् एकशाला, द्विशाला। इदानीं ग्रामे यदि पश्यामः, एकं मध्यस्थानं भवेत्, परितः प्रकोष्ठादिकं भवेत्,
किञ्चित् दूरं यदि गच्छामः द्वितीयं तादृशम् आगच्छति द्रविडभाषायाम् ओरु कट्टु रेण्डु कट्टु वीडु मूणु कट्टु वीडु नालु कट्टु वीडुன்னு சொல்வோம் द्रविडभाषायां प्रथमं तावत् एकं मित्तम् इति वदामः तत् परितः एकं गृहादिकं प्रकोष्ठादिकम् अन्तः यदि गच्छामः द्वितीयं तादृशं तद्विषये एकशाला द्विशाला त्रिशाला चतुश्शाला वर्धमानशाला वर्धमानशाला இதெல்லாம் தெரிஞ்சுக்கணும் प्रथमशाला तावत् स्वल्पा स्यात् द्वितीयशाला महती स्यात् तृतीयशाला ततोपि महती स्यात् तादृशरीत्या वर्धमानशाला नन्द्यावर्तशाला एवं स्वस्तिकशालायाः अवस्थानमेव अन्यथा स्यात् स्वस्तिकवत् स्यात् स्वस्तिकशाला पंचशाला हस्तिशाला इत्युक्ते मन्दिरेषु गजानां कृते काचन शाला न केवलं गजानां एवं तु गजशाला स्यात् अश्वशाला उष्ट्रशाला एतत् सर्वं स्यात् इति वदति तदनन्तरं मालिकालक्षणविधि सर्वमस्ति पद्ममालिका एतत् सर्वमस्ति अन्यत् नागरादि इदं मुख्यम् इदानीं सर्वं मया सामान्यतया उक्तं पञ्चप्राकाराः मया उक्ताः मध्ये किम् उक्तं गर्भगृहम् इति उक्तं किल तदेव प्रधानं गर्भगृहम् इति वदामः तस्य गृहस्य तस्य तावत् बहूनि नामानि मन्दिरम् इति वदामः किल वस्तुतः गर्भगृहम् इति कलशादारभ्य अधः पर्यन्तं यः प्रदेशः विद्यते यत् निर्मितं विद्यते तदेव मन्दिरं मन्दिरं नाम किं वयं तावत् प्राकारादिकं मेलयित्वा मन्दिरम् इति वदामः वस्तुतः मुख्यार्थः कः इत्युक्ते देवः यत्र विद्यते स एव प्रदेशः मन्दिरं प्रासादः वर्त्म सर्वं तस्य एव नाम बहूनि नामानि सन्ति तत् त्यजामि तद्विषये यदि पश्यामः तत्र षट् अंशाः सन्ति कति अंशाः षड् अंशाः अधस्तात् कश्चन अंशः सः अधिष्ठानवर्गः किं नाम अधिष्ठानवर्गः वर्ग तत्र प्रथमम् अधिष्ठानं तदनन्तरं पादाः तदनन्तरं प्रस्तरः तदनन्तरं तावत् तत्र ग्रीवा तदनन्तरं शिखरं तदनन्तरं स्तूपिः इति षड् भेदाः उदाहरणार्थं भवद्भिः दृष्टं स्यात् अधिष्ठानं नाम इदानीं वयम् इदेन्न सोल्वोम कीळे अल्ल तर पोडुवोमे बेस्मेंट इति वदामः किल बेस् कडकाल इति वदामः सत्यं तस्य किं नाम अधिष्ठानं बेस्मेंट अद् भूमेः अधस्तात् उपरि किञ्चित् पर्यन्तं सः प्रदेशः आगच्छति तस्य किं नाम अधिष्ठानम् इति नाम तदुपरि किं भवेत् इत्युक्ते एतादृशपादाः पिल्लर्स् इति वदामः ते भवेयुः तेषां पादाः इति नाम उपरि तावत् एतादृशः कश्चन विद्यते तस्य प्रस्तरः इति नाम एतावत्पर्यन्तं वयं जानीमः तदुपरि तावत् किञ्चित् एतादृशम् अस्ति किल तस्य कण्ठवत् किञ्चित् अवनतः कश्चन प्रदेशः स्यात् अन्तर्गतः कश्चन प्रदेशः स्यात् तस्य प्रदेशस्य ग्रीवा इति नाम उपरि एतादृशं किञ्चित् धूमवति विद्यते किल तस्य तावत् शिखरम् इति नाम तदुपरि कश्चन कलशः भवेत् तस्य तावत् कलशः अस्मिन् सम्प्रदाये तस्य स्तूपिः इति नाम तादृशशब्दः अस्मिन् अर्थे अस्माकं संस्कृतभाषायां तादृशव्यवहारः नास्ति परन्तु तन्त्रशास्त्रेषु स्तूपिः प्रायः इकारान्तः एव दृश्यते स्तूपी इति नकारान्तोपि नास्ति स्तूपी इति ईकारान्तः अस्ति पुल्लिङ्गशब्दः स्तूपी इति पक्षे स्त्रीलिङ्गशब्दोपि विद्यते सः कश्चन क्लेशः विद्यते लिङ्गविषये शब्दविषये च अत्र क्लेशः आगमशब्दः पुल्लिङ्गः एव किल परन्तु अत्र आगमम् इति नपुंसकलिङ्गः अस्ति आगमम् इति अस्ति शब्दकल्पद्रुमं यदि पश्यामः आगमम् इति नपुंसकलिशब्दम् अङ्गीकरोति सः ग्रन्थः कामिकम् எல்லாமே நபும்சகம் தான் அதனால் संस्कृतज्ञैः एवं भेदः अस्ति इति जागृतिः आवश्यकी அதுதான் சொல்றேன் நான் समापयामि इदानीम् अवगतं वा एकं मन्दिरम् एकं तस्य प्रासादः इति नाम तद् यदि स्वीकुर्मः तत्र षड् भेदाः प्रथमं तावत् अधिष्ठानम् इति तदनन्तरं पादाः इति तदनन्तरं प्रस्तरः इति तदनन्तरं ग्रीवा इति तदनन्तरं शिखरम् इति तदनन्तरं स्तूपिः इति एवं तत्र एकैकस्मिन् अपि अंशे बहवः अवान्तरांशाः विद्यन्ते अधिष्ठानम् इत्युक्ते तत्र बहवः विषयाः तेषां मिलित्वा अधिष्ठानवर्गः इति नाम तदनन्तरं तावत् पादाः यदि भवेयुः
पादः पिल्लर् इति सामान्यतया न भवेत्, पिल्लर् मध्ये बहवः अंशाः, तेषां मिलित्वा किं नाम पादवर्गः। इदानीं वयं किम् एतत् किं वदामः आङ्ग्लभाषायाम् उपरि विद्यमानं सीलिङ्ग् इति सामान्यं नाम। तत्र सीलिङ्ग् मध्ये एतावन्तः अंशाः यदि पश्यामः एवं रीत्या अवनतं किञ्चित् स्यात्, कुत्रचित् सिंहाः भवेयुः, कुत्रचित् व्याळाः भवेयुः, कुत्रचित् भूताः भवेयुः। एतस्य सर्वस्यापि नामानि सन्ति। मिलित्वा किं नाम तस्य प्रस्तरवर्गः। नासिका इति किञ्चित् स्थानं विद्यते, तस्य सर्वस्य प्रस्तरवर्गः इति नाम। उपरि तावत् ग्रीवा विद्यते, तत्रापि बहवः अंशाः, ग्रीवावर्गः, शिखरवर्गः, स्तूपिवर्गः। स्तूपी इति कलशः विद्यते, तत्र यदि पश्यामः वस्तुतः नालिकेरसदृशं किञ्चित् स्यात्, तत्र आम्रपर्णसदृशानि कानिचन भवेयुः, कलशसदृशः कश्चन भागः। एवञ्च अस्माभिः कलशस्थापनं क्रियते किल, तत् सदृशमेव किञ्चित् तत्र स्थाप्यते। सूक्ष्मया यदि सूक्ष्मेक्षिकया यदि पश्यामः तद् अवगन्तुं पारयामः। एतत् सर्वं किम् इत्युक्ते शिवस्य स्वरूपमेव। वयं किं वदामः, किं चिन्तयामः, वस्तुतः देवः अन्तः अस्ति, बहिः सर्वं केवलं क्रीडास्थानमिति चिन्तयामः। क्रीडास्थानं नास्ति, सम्पूर्णदेवालयः एव देवस्य पूर्णशरीररूपेण विद्यते। तत्र प्रधानतया विद्यमानप्रासादः तावत् स्थूलदेहः, अन्तः विद्यमानदेवस्य मूर्तिः तावत् सूक्ष्मदेहः, तस्य अन्तः यः मन्त्रः निक्षिप्तः आवाहितः सः जीवरूपः अस्ति। इत्येवं रीत्या मन्दिरस्य किं भावना कर्तव्या तद्वदति एकेन श्लोकेन अहं पूरयामि। मया तावत् सार्धैकहोरा स्वीकर्तव्या इति तैः उक्तं, पूर्णतया सार्धैकहोरा स्वीकृता मया। तदानीं तत्र अयं श्लोकः कथं भावयेत् इति। इदानीं शिवविषये अहं वदामि। बहिः प्रासादः दृश्यते किल, तद्विषये एकः ध्यानश्लोकः एवम् अस्ति। द्विपादं च त्रिणयनं भस्मकुण्ठितविग्रहं शूलशक्तिधनुर्घण्टा पाश गदाब्जकम् अष्टहस्तसमोपेतं सुपद्ममुकुटं तथा। पद्मम् इति एकं विद्यते किल, तदेव मकुटं विद्यते तस्य, देवः मकुटेन सह एव विद्यते किल, सुपद्ममुकुटं तथा। रक्तवर्णं विशालाक्षम् उपानम् अङ्घ्रिः उच्यते। उपानम् इति अधिष्ठानप्रदेशः कश्चन भागः, उपानभागः। अधिष्ठानवर्गे तावत् उपानम्, उपपीठम्। उपपीठम् इत्युक्ते केषुचित् मन्दिरेषु इदानीं तारासुरम्, अन्यत् शरभेश्वरमन्दिरं विद्यते किल, किं तत् तिरुवडैमरुदूर् समीपे किञ्चित् नडुक्कं तीर्थपेरुमल् कम्पहरेश्वरः इति शिवस्य नाम किमपि अस्ति वदामि। तत्र यदि पश्यामः मन्दिरस्य परितः उपवेशार्थं किञ्चित् स्यात्, तस्य उपपीठम् इति नाम, तदपि अधिष्ठानवर्गे अन्तर्भवति। एवञ्च उपानम् अङ्घ्रिदेशं स्यात्, उपानम् अङ्घ्रिरुच्यते। कुमुदं जङ्घदेशं स्यात्, कुमुदम् इति तत् एकः भागः, सः जङ्घा भवति। पट्टिका जानुरुच्यते, पट्टिका इति कश्चन प्रदेशः, सः शिवस्य जानुप्रदेशः। पद्मान्तं मूर्तिरुच्यते। एवं शिवस्वरूपं तु स्थूललिङ्गाकृतिः भवेत्। एतेन किं भवति, सम्पूर्णं विमानं विद्यते किल, तस्य बहवः भागाः सन्ति। षड्भागाः इति प्रधानतया मया प्रतिपादितं, पञ्चापि भागाः। एकैकस्मिन् अपि भागे कश्चन षडध्वानः इति षड्विधमन्त्राः, तेषां मन्त्राणां तत्र न्यासः कर्तव्यः इति बहुधा वर्णितं विद्यते। अतः एतादृशरीत्या टेम्पल् मैनेज्मेंट इति उक्तं। मया तावत् टेम्पल् निर्माणं कथं, निर्माणविषये एतावन्तः विषयाः सामान्यतया उक्ताः, यथा समयम् उक्ताः। प्रायः भाविकाले इदानीं श्रुते झटिति उपयोगाय किमपि न भवेत्, भाविकाले एव स्यात्। कदाचित् एते सर्वेपि विषयाः युष्माकं सर्वेषाम् उपयोगदायिनः भवेयुः इति विश्वासेन ईश्वरं प्रार्थ्य विरमामि। नमांसि।